अर्जुन विषाद योगः। अनन्तरं द्वितीय अध्यायः अस्ति साङ्ख्ययोगः। अत्र साङ्ख्ययोगः इत्युक्ते किं? तर्हि शरीरः तथा आत्मा अस्य विषये अत्र विवरणम् अस्ति। अनन्तरं भगवान् स्थितप्रज्ञस्य कानि लक्षणानि सन्ति, स्थितप्रज्ञस्य आचरणं कथं भवेत्, इन्द्रियनिग्रहं कथं करणीयम् अथवा किमर्थम् आवश्यकम्, एतत् सर्वम् अर्जुनाय उपदिशति द्वितीये अध्याये साङ्ख्ययोगे। प्रथमे अध्याये अर्जुन विषादयोगे प्रथमम् अर्जुनः यदा स्वस्य पुरतः स्वस्य पितामहः, गुरुः, मित्राणि, बान्धवान्, एतान् सर्वान्, मातुलाः, एतान् सर्वान् पश्यति, तत्र तस्य मनसि दुःखम् आगच्छति। सः विषादं करोति, अहं युद्धं कर्तुं न इच्छामि, मम गात्राणि सिदन्ति इति सः वदति। अतः भगवान् प्रथमं तु अर्जुनं प्रोत्साहनं ददाति। अनन्तरं कठोरवचनैः तस्य निर्भत्सना अपि करोति। दुःखेन अश्रुपूर्णे अर्जुनस्य नेत्रे आस्तां तादृशस्य अर्जुनस्य भगवान् सान्त्वनम् अपि करोति। अनन्तरं वदति कथं निर्भत्सना करोति, तर्हि एतादृशे विषमे काले अस्वर्गम् अकीर्तिकरं विषादं त्वयि कथम् उपपद्यते। एतद् नीचं हृदय दौर्बल्यं त्यक्त्वा भवान् त्वम् उत्तिष्ठ इति सः उपदिशति, आदेशति। परन्तु अनन्तरं श्लोक चतुर्थः श्लोकतः दशम श्लोकपर्यन्तम् अर्जुनः वदति, तस्य सम्भ्रमः अस्ति। सः वदति कि भीष्मद्रोणौ तो पूजनीयौ, मम पितामहः, मम गुरुः, तर्हि ताभ्यां सह अहं कथं युद्धं करिष्यामि। तदपेक्षया भैक्षम् अपि श्रेयः इति अहं मन्ये। एतादृशानां महानुभावानां हननेन प्राप्यमाणं स्वर्गं वा सुखानि तानि सर्वाणि रक्तमिश्रितं भवन्ति। युद्धे अस्माकं जयः भवेत् वा कौरवाणां जयः भवेत्, तयोः किं श्रेयः इत्यपि वयं ज्ञातुं न शक्नुमः इति सः वदति। शत्रुपक्षे अस्माकं पुरतः कौरवाः सन्ति, तर्हि तान् कौरवान् हत्वा वयं जीवितुम् अपि न इच्छामः, तर्हि किमर्थं तेषां हत्यां करिष्यामः। अतः मम बुद्धिः लोभाविष्टः अस्ति, मोहाविष्टः अस्ति। अहं भवतः शिष्यः, तर्हि अहं प्रार्थयामि इति सः भगवन्तं वदति। अहं भवतः शरणागतम् अस्ति, अतः माम् उपदिशतु। युद्धात् अनन्तरं शत्रुपीडारहितं समृद्धं राज्यं देवानाम् अपि अधिपत्यम् अहं प्राप्नोमि चेदपि मम शोकस्य निवारणं न भवति इति अहं पश्यामि। अतः अहं युद्धं न करिष्यामि इति उक्त्वा सः मौनेन तिष्ठति। तदा भगवान् तं किञ्चित् हसन् उपदेशं करोति। अत्र एव वस्तुतः गीता उपदेशस्य आरम्भः भवति। भगवान् वदति, त्वम् अशोचान् प्रति शोचसि, पंडितः इव भवान् त्वं वदसि एव, परन्तु पंडिताः मृतान् जीवितान् च प्रति न शोचन्ति। एते सर्वे राजानः अहं त्वं च इतः पूर्वं सर्वदा आसन्, इतः परम् अपि सर्वदा भविष्यन्ति। कौमारं यौवनं वृद्धत्वं अस्माकं देहे भवति। तथैव देहिनः अन्यदेहस्य अपि प्राप्तिः भवति इति ज्ञात्वा धीरः अस्मिन् विषये कदापि न चिन्तयन्ति। शीतोष्ण सुख दुःखादिकं यत्किमपि अस्ति तत् सर्वं भवान् सहस्व। असद्
असद्भावः न विद्यते एव तथैव सद्भावस्य अभावः अपि नास्ति। अनन्तरं भगवान् वदति आत्मा न हन्ति न हन्यते अपि। ये अज्ञानिनः जनाः सन्ति ते आत्मानं मृतं मन्यते अथवा आत्मा तस्य जन्म भवति इति तेषां चिन्तनम् अस्ति। परन्तु आत्मा न जायते न म्रियते अपि। आत्मा जन्मरहितः नित्यः सनातनः पुराणश्च अस्ति। शरीरस्य नाशः तु भवति, परन्तु आत्मनः नाशं न भवितुम् अर्हति इति त्वं जानीहि। अतः आत्मा कथं वा कथं कस्य अथवा हानिं कर्तुं शक्नोति, कथं कम् अपि हन्ति अथवा घातयति, तर्हि भवान् कं मारयति इति भवतः यत् किमपि चिन्तनम् अस्ति तत् न योग्यं। भवान् न मारयति। यथा जनाः जीर्णवस्त्रं त्यक्त्वा नूतनवस्त्रं धारयन्ति, तथा देही अपि शरीरवस्त्रं त्यक्त्वा नूतनं शरीरं धारयति। एषः आत्मानं शस्त्राणि न छिन्दन्ति, अग्निः न दहति, जलम् आर्द्रीकर्तुं न शक्नोति, वायुः शोषितुं न शक्नोति। आत्मा नित्यमस्ति, सर्वव्यापी, स्थिरः, शाश्वतः, अव्यक्तः, अचिन्त्यः, अविकारी अस्ति। एवं सर्वं ज्ञात्वा त्वं शोचितुं न अर्हसि, शोकं कर्तुं न अर्हसि। यदि एषः आत्मा शरीरचक्रे पुनः पुनः जन्म प्राप्नोति, मृत्युः अपि प्राप्नोति, तर्हि तत्र शोकस्य अवकाशः एव नास्ति। जातस्य हि ध्रुवोः मृत्युः। यः जन्मं प्राप्नोति तस्य मृत्युः तु भवति एव। अनन्तरं मृतस्य अपि जन्म भवति एव। तर्हि मृतस्य जन्म अपि अवश्यं भवति। अनन्तरं मृत्युः अपि अवश्यं भवति एव। अतः अस्मिन् अपरिहार्ये विषये त्वं शोकं कर्तुं न अर्हसि। प्राणिनः जन्मनः पूर्वं अव्यक्तः सन्ति। मरणान्तरमपि अव्यक्तः सन्ति। तर्हि व्यक्तकालः किं? तर्हि व्यक्तता केवल जीवनकाले अस्माकं जीवनम् अस्ति, तदा एव वयं व्यक्तकालः अस्ति। अतः किमर्थं शोकः, किमर्थं विलापः इति भगवान् पृच्छति। अनन्तरं भगवान् वदति, कश्चित् एनम् आत्मानम् आश्चर्यवत् पश्यति, अन्यः कश्चन एनम् अद्भुतम् इव वदति, अपरः एनम् अद्भुतम् इव शृणोति, अन्यः कश्चन तु श्रुत्वा अपि एनं नैव जानाति। अयं देही सर्वस्य देहे नित्यम् अवध्यः अस्ति, तस्मात् सर्वाणि भूतानि आगच्छन्ति। अतः त्वं शोकं कर्तुं न अर्हसि। अनन्तरं भगवान् वदति, भवान् तु क्षत्रियः। तर्हि यदि वयं धर्मस्य विचारं कुर्मः, तर्हि क्षत्रियस्य तव धर्मात् अन्यत् किं श्रेयः अस्ति? धर्मयुद्धम् इति तु भवतः कृते उद्घाटितं स्वर्गद्वारम् एव अस्ति, यत् पुण्यशालिनः क्षत्रियाः एव प्राप्नुवन्ति। अतः एतत् न युद्धम्, एतत् भवतः कृते उद्घाटितं स्वर्गद्वारम्। यदि भवान् तस्य तिरस्कारं करोति, तर्हि अधर्मः, अकीर्तिः, पापं च भवति। जनाः तव अकीर्तिं वदिष्यन्ति, महारथाः तव सामर्थ्यं निन्दिष्यन्ति, भयेन युद्धात् त्वं निवृत्तः अभवः इति चिन्तयिष्यन्ति। माननीयस्य अकीर्तिः मरणात् उपरि भवति। युद्धे मृतः यदि त्वं भवसि, तर्हि स्वर्गप्राप्तिः तु भवति एव, परन्तु विजयी भवति चेत् राज्यं प्राप्तुं शक्नोति।
अतः सुख दुःखे लाभालाभौ जयाजयौ समे मन्यस्व दृढनिश्चयं कृत्वा उत्तिष्ठ एवं भवान् त्वं करोषि तर्हि पापं न प्राप्स्यसि। अनन्तरं भगवान् वदति, हे अर्जुन, परमार्थ वस्तुनि विषये एषः मार्ग तुभ्यम् उक्तः अस्ति, तत् प्राप्त्यर्थम् ऊर्ध्वम् उपायं सूचयिष्यामि। यदि त्वां बुद्धिम् आश्रयसे तर्हि कर्मबन्धात् मुक्तो भवितुम् अर्हसि। कर्मयोगस्य आचरणे प्रारम्भस्य नाशः न भवति। इत्युक्ते अवश्यं फलं तु प्राप्नोति, लभ्यते एव। अस्य धर्मस्य किंचित् एव मात्रेण अनुसरणम् अपि महतः भयात् अस्मान् रक्षति। अतः ये अपण्डिताः वेदवाक्यरताः सन्ति, ये कर्मफलम् इच्छन्तः सन्ति, ते स्वर्गप्राप्तिः एव जन्म साफल्यम् इति मत्वा तदर्थं वेदोक्तविधिनां यागादि कर्माणि कुर्वन्ति। एते अज्ञानिनां बुद्धिः निश्चयात्मिका चेदपि समाधौ न वर्तते। वेदाः त्रैगुण्यविषयात्मकाः सन्ति, परन्तु ज्ञानिनः ब्राह्मणानां तत्र किं प्रयोजनं? त्वं निस्त्रैगुण्यं निर्द्वन्द्वं नित्यसत्त्वस्थः निर्योगः क्षेमवान् भव। तव अधिकारः केवलं कर्माचरणे, न तस्य फले। त्वं तु कर्मफलहेतुः, तथापि त्वं अकर्मणि तव संगः। फलासक्तिः त्यक्त्वा त्वं योगम् आचरन् कर्माणि कुरु। सिद्धसिद्ध्यौ समभावना एव कर्मयोगः इति त्वं जानीहि। ज्ञानयोगात् फलापेक्षया कृतं कर्म अत्यन्तं नीचम् इति ज्ञात्वा त्वं ज्ञानयोगनिष्ठः भव। फलापेक्षिणः दीनाः एव ज्ञानयोगिनः कर्मफलत्यागेन जन्मबन्धविमुक्ताः भवन्ति, मोक्षं च प्राप्नुवन्ति। यदा तव बुद्धिः मोहकालुष्यम् अतिक्रमति, तदा एव त्वं वैराग्यं प्राप्स्यसि। श्रुति विषये संशयात्मिका बुद्धिः यदा समाधौ स्थिरा स्थास्यसि, तदा त्वं योगं प्राप्स्यसि। अनन्तरं भगवान् वदति अनन्तरम् अर्जुनः पृच्छति कि स्थितप्रज्ञस्य किं लक्षणं, किम् आचरणं, तस्य आचरणं कथं भवति, स्थितप्रज्ञ कथं भाषते, कथं व्रजते इति। तदा भगवान् विवृणोति, यदा मनोगतान् सर्वान् अभिलाषान् भवान् त्यजति, यः अस्ति स्थितप्रज्ञः सः मनोगतान् सर्वान् अभिलाषान् त्यजति। यः आत्मनि स्वयं एव सन्तुष्टः अस्ति, सः स्थितप्रज्ञः इति उच्यते। यस्य मनः सुखेषु अनुद्विग्नं दुःखेषु अनुद्विग्नं सुखेषु स्पृहारहितं च अस्ति। यः रागभयक्रोधः रहितः अस्ति, सः स्थिरबुद्धिः इति उच्यते। यः सर्वदा अतिस्नेहरहितः शुभाशुभं प्राप्यं यः न अधिकं तुष्यति अथवा न द्वेष्टि, तस्य प्रज्ञा प्रतिष्ठिता। कच्छपः यथा अंगानि संकोचयति, तथैव यः कच्छप अंगानि इव इन्द्रियाणि विषयेभ्यः निवारयति, तस्य प्रज्ञा प्रतिष्ठिता। रोगिणः रसाभावात् विषयान् त्यजन्ति, रोगिणः रसाभावात् विषयान् त्यजन्ति, परन्तु तद्विषयक स्नेहः प्रीतिः तेषां न अपगच्छति। परन्तु परमात्मज्ञानेन यदि वयं परमं द्रष्टुं शक्नुमः, परमं दृष्ट्वा विषये रसः अपि अपगच्छति, विषयासक्तेः नाशं भवति। विषयासक्तिः नाशस्य कारणम् अस्ति परमात्मज्ञानम् इति त्वं जानीहि। यः विषयम् एव चिन्तयति, तस्य विषयासक्तिः भवति। तेन
कामः, कामात् क्रोधः, क्रोधात् सम्मोहः, सम्मोहात् स्मृतिविभ्रमः, बुद्धिनाशश्च भवति। बुद्धिनाशेन तादृशस्य विषयासक्तस्य सर्वनाशम् एव सम्भवति। यस्य इन्द्रियाणि स्ववशे सन्ति सः आसक्तिं विना विषयान् अनुभवन् अपि सर्वदा प्रसन्नः भवति। प्रसादेन सर्वदुःखं शमनं भवति, सर्वदुःखानां नाशं भवति। तादृशस्य बुद्धिः समाधौ सुस्थिरा तिष्ठति। अयुक्तस्य न बुद्धिः न भावना अपि। भावनारहितस्य शान्तिः न भवति, अशान्तस्य सुखं च न। जले प्लवमानां नौकां वायुः यत्र तत्र कुत्र अपि नयति, तथैव विषयेषु प्रवृत्तम् एकम् इन्द्रियम् अपि तस्या प्रज्ञां हरति। वायुः यथा नद्यां नावमिव विषयासक्तस्य इन्द्रियवशं मनः बुद्धिं हरति, तथैव यस्य इन्द्रियाणि परन्तु यस्य इन्द्रियाणि निगृहीतानि सन्ति तस्य प्रज्ञा प्रतिष्ठिता भवति। सामान्यजनाः लौकिकविषयेषु व्यवहरन्ति, परन्तु परमार्थचिन्तनं न कुर्वन्ति। किन्तु संयमी आत्मतत्त्वविषये जागरूकः तिष्ठति, सः लौकिकविषयेषु न वर्तते। निरन्तरं प्रविशन्तं जलं प्रवाहेन अपि यथा समुद्रम् अचलं स्थिरं च तिष्ठति, तथा यः सर्वकामाः प्रविशन्तः अपि स्थिरः तिष्ठति सः शान्तिं प्राप्नोति। यः कामी अस्ति सः कदापि शान्तिं न प्राप्नोति। अतः अर्जुनः आत्मनिष्ठस्य अवस्था एवम् अस्ति। आत्मज्ञानी कदापि न मुह्यते। मरणकाले अपि अस्याम् अवस्थायां स्थित्वा एव सः ब्रह्मनिर्वाणं प्राप्नोति इति अस्ति द्वितीयोऽध्यायः। धन्यवादः। उत्तमं, सम्यक् उक्तवती सर्वं। केवलमेकम् अहं योजयामि अत्र प्रत्येकं श्लोकस्य केवलम् अर्थकथनं न भवेत्, सारः अपेक्षितः। वयं किं वदामः, अध्यायस्य सारं वदतु। तर्हि सारः अस्ति, तत्र किम् अस्ति, तर्हि तत्र किं धातव्यम्, एतदपि महत्त्वपूर्णमस्ति। उत्तमं, भवती तु उत्तमं कृतवती, सम्यक् कृतवती वर्णनं। किञ्चित् अधिकम् उत्तमं कथं भवेत्, अतः अहं वदामि एतदपि पर्याप्तं, सम्यक् अस्ति। किन्तु किञ्चित् अधिकम् आवश्यकं किम् अस्ति, तर्हि तत्र सन्दर्भः अपि दातव्यः। केवलं श्लोकस्य अर्थकथनं न सम्यक् अवगमनं न भवति। किमर्थम् एषः विषयः आगतः, पुनः कति विषयाः तत्र सन्ति, एतत् सर्वं संक्षेपेण आदौ वक्तव्यं, तेन एव सारः इति उच्यते। उदाहरणार्थं यदि वदामः कि प्रथमं तु अर्जुनस्य पुनः विषादः एव अस्ति, तर्हि प्रथमं भगवान् ताडयति, अनन्तरं द्वितीयः भागः किम् आगच्छति, तस्य कृते प्रथमं पुनः अर्जुनः यदा वदति एतत् सर्वं, तस्य समाधानं न भवति। प्रथमं तु भगवान् ताडयति, एषः विषयः, इदानीं प्रसङ्गः कः, भवतः चिन्तनं किम् इति विषये भगवान् कुपितः भवति, ताडयति। किन्तु अनन्तरं पश्यति, अर्जुनस्य अवस्थां यदा जानाति, तदा पुनः सः किञ्चित् सौम्यः भवति। पुनः किञ्चित् एतत् ताडनं न योग्यं, केवलं ताडनं न योग्यं, तर्हि तस्य समाधानं करणीयम् इति विचिन्त्य पुनः एकैकं विषयम् अग्रे नयति। तर्हि कति प्रथमं किं विषयं वदति, अर्जुनस्य यत् विपरीतं ग्रहम् अस्ति, विपरीतचिन्तनम् अस्ति, किं च विपरीतम्, अपसमरः कः, अहं मारयामि, एतद् घोरकर्म अस्ति, युद्धस्य एव घोरकर्म, अहं न करोमि इति प्रथमं। तर्हि तदर्थं भगवान् प्रथमं विषये आनयति। कि भगवान् भवतः चिन्तनमस्ति, भवान् मारयति, किन्तु भवान् किमपि न मारयति। रेणुका भगिनी, रेणुका भगिनी, तर्हि भवान् किमपि न मारयति, एतत् न भवति, भवतः हस्ते एव नास्ति। अतः
ब्रह्मतत्त्वविषये सः वदति किञ्चित्। तर्हि मूलतत्त्वं किमस्ति आत्मा इति, तत् कदापि न म्रियते, भवान् न मारयति, तत् न म्रियते, कोऽपि मारयितुं न शक्नोति। तर्हि प्रथमम् एकः विषयः आगच्छति, अतः एषः विषयः आगतः। तत्र आत्मा किम्, आत्मा कथं न म्रियते, आत्मा भवान् मारयति इति न, इति प्रथमः विषयः। अतः प्रथमं तत् सर्वं भगवान् वदति। पुनः एतत् स्वीकृतम् अर्जुनेन, अतः अहं न मारयामि, योग्यं। तत्र आत्मा कदापि न म्रियते, केवलं शरीरत्यागं कृत्वा नूतनं शरीरं धारयति, अवगतं। किन्तु तथापि एतत् घोरकर्म तु अस्ति एव, अहं शरीराणि तु मारयामि किल, आत्मा न म्रियते किन्तु शरीराणां हत्या तु भवति एव। तर्हि तदा किमर्थं करणीयम्? अतः द्वितीयः विषयः आगतः, एतद् भवतः धर्मः, स्वधर्मः अस्ति। धर्मः यदा अस्ति, भवतः धर्मः क्षत्रियधर्मः, अतः भवता युद्धं करणीयमेव। युद्धम् इत्युक्ते न धर्म्ययुद्धं करणीयं, धर्मस्य रक्षणार्थं धर्म करणीयम्, अहिंसायाः रक्षणार्थं हिंसा करणीया इति तत्र तत्त्वं वक्तुं सः प्रथमं तु स्वधर्मविषये वदति। पुनः प्रश्नः आगच्छति, ये भवान् वदति एतद् योग्यम्, अहं न मारयामि, अवगतं। द्वितीयं मम स्वधर्मः इति अपि अवगतं, मम धर्मः क्षत्रियः, अतः मया करणीयम्, एतद् युद्धं करणीयं। तथापि पुनः हत्या तु हत्या एव मया स्वधर्मेण कृतं वा किमपि न करोमि इति अपि स्वीकृत्यापि हत्या तु मम मम हस्ते तु भविष्यति एव। तर्हि हत्या घोरकर्म तु अस्ति एव, तेन मम कृते मोक्षप्राप्त्यर्थं तस्य अवरोधः तु भवति एव। मम मम धर्मः अस्ति, अतः अहं कृता, मया कृतं, योग्यम्। अहं केवलं शरीराणि एव मारयामि इति अपि योग्यं, किन्तु तथापि शरीराणां हत्या इति अपि मम एव, मम हस्ते एव भवति, अतः मम कृते तु तत् पापं तु भवति एव। अतः तृतीयः विषयः आगच्छति, कर्मयोगः। भगवान् तदा वदति कि कर्मणः बाह्यस्वरूपं न महत्त्वपूर्णं, बुद्धिः महत्त्वपूर्णा, अतः तृतीयः विषयः आगतः। तृतीये विषये भगवान् वदति बुद्धिः महत्त्वपूर्णा अस्ति कर्मणः पृष्ठतः। कया बुद्ध्या भवान् एतत् कर्म करोति तद् महत्त्वपूर्णमस्ति। हत्या केवलं बाह्यस्वरूपमस्ति, किन्तु सैनिकेन कृता हत्या तथा चौरेण कृता हत्या इति भिन्ना। अतः सः वदति बुद्धिः कथं महत्त्वपूर्णा अस्ति, अतः बुद्धिविषये तदागच्छति। पुनः तत्र फलाशां त्यक्त्वा यत् कर्म क्रियते, अतः तत्र तुलनां कर्तुं भगवान् तस्य वेदैः यद् उक्तमस्ति काम्यकर्म, तस्य विषये वदति। वेदे यत् उक्तमस्ति तत् काम्यकर्म अस्ति, तत् केवलं फलाशां स्वीकृत्य तत् कुर्वन्ति, अतः तद् न करणीयं, तद् अयोग्यं। न करणीयमिति न, किन्तु फलाशां त्यक्त्वा करणीयं। फलाशां महत्त्वपूर्णा अस्ति। यदि फलाशां त्यक्त्वा यदि कर्म क्रियते तर्हि तस्य बन्धनं न भवति इति वक्तुं कर्मयोगस्य विषये तृतीया भागे तदागच्छति। तर्हि बुद्धिः यदा महत्त्वपूर्णा अस्ति, तर्हि अर्जुनस्य पुनः कथनं भवति, एतत् इदानीम् अवगतं, तस्य किञ्चित् समाधानं जातं, किन्तु पुनः प्रश्नः कि बुद्धिः साम्या करणीया, युक्ता करणीया इत्युक्ते किं, कथं ज्ञायते बुद्धिः साम्या अस्ति वा, स्थिरा अस्ति वा? यस्य बुद्धिः स्थिरा कथं ज्ञायते? अतः चतुर्थः भागः आगच्छति, तस्य प्रश्नः, स्थितप्रज्ञः यस्य बुद्धिः स्थिता अभवत् सः कीदृशः अस्ति? अतः चतुर्थे भागे पुनः स्थितप्रज्ञस्य लक्षणानि वदति। वयं द्रष्टुं तु न शक्नुमः, बुद्धिः यदा बुद्धिः स्थिरा भवति तदा तस्य वर्णपरिवर्तनं भवति, आदौ श्वेतवर्णीयः अस्ति, अनन्तरं रक्तवर्णीयः भवति वा, तादृशं न वदति, तादृशं द्रष्टुं न शक्नुमः। तस्य भौतिकी मापनं किमपि नास्ति, तर्हि कथं मापनीयं करणीयं? तर्हि तदर्थं लक्षणानि द्रष्टव्यानि। मनुष्यस्य स्वभावे कीदृशाः परिणामाः भवन्ति तद् दृष्ट्वा एव ज्ञातुं शक्यते एतस्य बुद्धिः स्थिरा अस्ति वा न। अतः स्थितप्रज्ञस्य लक्षणानि उक्तानि सन्ति। पुनः प्रश्नः आगच्छति, यदि बुद्धिः स्थिरा भवति तथापि जनाः किमर्थं पापं कुर्वन्ति? तर्हि तदर्थम् अन्ये विषयः अपि आगतः कि तत्र विषयाणां पृष्ठतः मनः धावति।
यद्यपि सः चिन्तयति, सः जानाति एतत् अयोग्यं, तथापि मनः तु चञ्चलमस्ति। मनः इन्द्रियाणां विषये पृष्ठतः धावति। अतः इन्द्रिया तस्य विषये एव ध्यानं भवति, तेन क्रोध एतत् सर्वम् अग्रे भवति इति सर्वः विषयः आगतः, एषः विषयः आगतः। अतः किं करणीयम्? अन्तिमः उपदेशः कः? बुद्धिः स्थिरा करणीया, अनन्तरं स्थिरा बुद्ध्या समबुद्धिः भवेत्, समबुद्ध्या कर्म करणीयमेव। तत्र समबुद्धिः इत्युक्ते तत्र लाभः भवेत् अलाभः भवेत्, जयः भवेत् वा पराजयः भवेत्, द्वन्द्वातीत भूत्वा, द्वन्द्वातीता बुद्धिः इति समबुद्धिः। तत् कृत्वा किमपि फलाशां त्यक्त्वा कर्म करणीयमिति एतत् उक्त्वा तत्र समापनं भवति। अतः एते विषयः आगतः। भवती सर्वम् उत्तमम् उक्तवती, श्लोकस्य प्रत्येकं श्लोकं स्वीकृत्य अर्थं सम्यक् उक्तवती, किन्तु एतत् किञ्चित् आवश्यकमासीत् इति सार यदा वदामः तर्हि किं वक्तुमिच्छति पहिल्यांदा अगदी थोडाच वेळ असेल तर माणूस काय म्हणतो, 2 मिनिटात मला सांग. मग कहना क्या चाहते हो, सगळं सांगितलं, एवढं वर्णन केलं, पण नक्की काय घेऊ मी, किं धातव्यम इति महत्वपूर्ण असते. आता सार इत्युक्ते 2 मिनिटं दिलेत बोल, आता 2 मिनिटाच्या पेक्षा थोडी जास्त दिलेत, आणखीन बोल, मग आणखीन बोल, असं असं सांगता आलं पाहिजे. एतदेव किंतु उत्तमम् अभवत्. अस्तु, तृतीय अध्यायः कः? अहं वदामि। हा, कीर्ति भगिनी भवानपि सम्यक् उक्तवान्, द्वितीय अध्यायविषये तृतीय अध्यायविषये अपि। सारं वक्तुम् इच्छामि। तर्हि एकं वाक्यमपि स्वीकृत्य, कर्मयोगस्य सारः यदा भवान् अध्यापति, कर्मः करणीयः एव। नियतं कर्मं प्रत्येकस्य विषये आवश्यकम् एव। यदा अर्जुनः युद्धं न कर्तुम् इच्छामि, तदा भगवान् वदति युद्धं तु करणीयम् एव। क्षत्रियस्य कर्मः अधर्मस्य रक्षणं कृते युद्धः आवश्यकः एव, युद्धम् आवश्यकम् एव। नियतं कर्मं छात्राणां कृते अपि आवश्यकं। यदा अवसरः अस्ति चेत् किमपि अध्यायं स्वीकृत्य वर्गे तस्य अध्यायस्य विषये वक्तव्यम् इति प्रत्येकस्य छात्रस्य कर्तव्यं नियतं कर्मम् इति अहं मन्ये। अग्रिमं प्रश्नम् आगच्छति, कर्मणः बन्धनं तु भवति, तदा मोक्षं किं कः प्राप्नुयाम्? तदा भगवान् वदति कर्मं तु करणीयं, परन्तु फलाशाः त्यक्त्वा करणीयम्। असूया विनाश श्रद्धया कर्मं करणीयम्। तदा तस्य कर्मणः बन्धनं न भवति। सृष्टेः अपि सूर्य चन्द्र अपि यज्ञार्थं फलाशां त्यक्त्वा यज्ञं करोति अपि। सूर्य ऊर्जा प्रदानं करोति, चन्द्र शीतलता प्रदानं करोति, वृष्टिः भवति इति अपि सृष्टेः कृते यज्ञाः एव। सैनिकाः, शिक्षकाः, कर्मकरिः, संसारे अपि यज्ञः अपि प्रचलन् अस्ति। श्रद्धया विना ये जनाः कर्म कुर्वन्ति, तस्य बन्धनं न भवति। ज्ञानवान् मनुष्यः अपि प्रकृतेः सदृशं चेष्टते। अतः ज्ञानवान् मनुष्याणां कृते अपि कर्म आवश्यकम्। इन्द्रियाणां वशं न आगच्छेत्, युद्धस्य कर्मं वा नियतं कर्मं करणीयमपि। अग्रिमं विषयम् आगच्छति, इन्द्रियाणां तु विषये आसक्ति अस्ति, तदा कथं वर्तनीयम्? तदा भगवान् वदति इन्द्रियाणाम् अपेक्षया
मनः श्रेष्ठः। बुद्धिः तु इन्द्रियेभ्यः मनः परः, मनसः बुद्धिः परः, परन्तु आत्मा तु बुद्धेः अपि परतः। अतः आत्मना आत्मानं संस्तभ्य दुर्जनं कामरूपं त्यजतु इति भगवान् वदति तृतीय अध्याये। सम्यक्, उत्तमम्। एतत् योग्यं। सारमेव उक्तवती, सम्यक् उक्तवती। प्रत्येकं श्लोकस्य केवलम् अर्थम् इति न आवश्यकं, योग्यमेव। एतत् तादृशं भवती उत्तमं उक्तवती। केवलम् अहं पुनः किञ्चित् तु मया तत्र योजनीयमेव इति अस्ति, अतः योजयामि। तर्हि तत्र किमस्ति, प्रथमम् एषः विषयः किमर्थम् आगतः? तृतीय अध्यायस्य प्रारम्भः किमर्थं? कर्म करणीयं योग्य, एतद् अस्ति। कर्मयोगः, कर्मविषये एव आगतः विषयः। किन्तु प्रथमं विषयः किमर्थम् आगतः? अर्जुनस्य प्रश्नः कः इति प्रथमं तु द्वितीय अध्यायपर्यन्तम् अर्जुनस्य एकैकं समाधानं भवति। प्रथमम्, अहं न मारयामि, योग्यं। द्वितीयं, मम क्षत्रियधर्मः मया करणीयं। तृतीयं, कर्मणः पृष्ठतः बुद्धिः महत्त्वपूर्णा इति अस्ति। इदानीं कर्मणः पृष्ठे यदा बुद्धिः महत्त्वपूर्णा अस्ति, एतत् सिद्धं। किन्तु यदि केवलं बुद्धिः महत्त्वपूर्णा अस्ति तर्हि बुद्धेः विचिन्तनं कृत्वा कर्म किमर्थं करणीयं? कर्म यदि त्यजामः, केवलं बुद्धिः तु मम समा अस्ति, समबुद्धिं करोमि, कर्म न करोमि, किमर्थं कर्म करणीयम्? एतत् तु न सिद्धं जातं। द्वितीय अध्यायपर्यन्तं भवान् एतत् करोतु इति आग्रहेण भवान् उक्तवान्, अर्जुनः वदति। तर्हि किन्तु एतत् तु न सिद्धं जातं कि कर्म करणीयमेव। कर्म करोतु वा मा करोतु, बुद्धिः समा महत्त्वपूर्णम् इति बुद्धेः महत्त्वम् आदौ भगवान् वदति। अतः अर्जुनस्य प्रश्नः आगच्छति, बुद्धिः मम यदि समा भवति, युक्ता भवति, पर्याप्तं न भवति वा? कर्म करणीयं वा न करणीयम् इति तत्र न सिद्धं भवति। कर्म करोमि वा न करोमि, तत्र तदर्थम् आदेशः कुत्र आगच्छति? एतत्तु न आवश्यकं। कर्म करोमि वा न करोमि, तद् योग्यं, तदपि योग्यं। निश्चयेन कर्म तु करणीयमेव इति सिद्धं न भवति। बुद्धिः महत्त्वपूर्णा अस्ति, बुद्धिः समातां मम बुद्धिः समा करोमि, समबुद्ध्या अहं चिन्तनं करोमि, भगवता चिन्तनं ध्यानं करोमि, कर्म एव, युद्धमेव करणीयं किमर्थम्? अतः एषः विषयः आगतः। इदानीं भगवान् स्पष्टतया वदति, न कर्म तु अत्यावश्यकमेव। भवता बुद्धिः सम भवेत् वा न भवेत्, बुद्धिः सम आवश्यकी, तद् भवेत् वा न भवेत्, कर्म तु अत्यावश्यकं। प्रत्येकं जनेन कर्म तु करणीयमेव। किमर्थं? कर्मणा विना तु जीवितुमपि न शक्नोति। किमपि तु प्रत्येकं कार्ये कर्म तु अस्ति एव। कर्मणा विना जीवनम् अशक्यं, सृष्टेः चलनम् आवश्यकम्, अशक्यं। तर्हि सृष्टेः चलनवलनं भवेतु, सृष्टिचक्रं चलेत्, तदर्थमपि कर्म तु आवश्यकं। कर्म तु मया एव निर्मितमस्ति, मया एव निर्मितमस्ति एतत् सर्वम्। अतः अहमपि करोमि। मम एतत् सृष्टेः निर्माणमिति एव कर्म अस्ति। तत् सृष्टेः निर्माणं, सृष्टेः चलनं, धारणं, पोषणम् इति कर्म एव। एतत् मया एव तत् कर्म कृतमस्ति। तत्र बुद्धिः यद्यपि समभवति, तथापि कर्म तु करणीयमेव। जनानां कृते सर्वे जनाः तादृशाः न सन्ति। तेषां बुद्धिभेदः न करणीयः। ये ज्ञानी अस्ति तस्य कृते कर्म करणीयम् एव इति नास्ति, अत्यावश्यकं नास्ति, किन्तु तेनापि करणीयं। किमर्थं? तर्हि तस्य आदर्शः भवेत् जनानां पुरतः। अतः तेनापि कर्म करणीयं, किन्तु कथं करणीयं केवलम् इति महत्त्वपूर्णमस्ति। अनन्तरं पुनः विषयः, अन्तिमः विषयः किमर्थम् आगतः? पुनः अर्जुनः वदति, एतद् योग्यं, भवान् वदति कर्म तु करणीयम्, एतत् सर्वं। तर्हि एतत् सर्वं ज्ञात्वा अपि जनाः पापं किमर्थं कुर्वन्ति?
तत्र पाप किमर्थं भवति जनैः ते सर्वं जानन्ति, तेषां सर्वेषां बुद्धिः अपि समा, कर्म अपि ते कुर्वन्ति, किन्तु तथापि एतत् सर्वं ज्ञात्वापि तत्र तेषां वर्तने पापं किमर्थं दृश्यते, भ्रष्टाचारः वा तादृशः एते जनाः किमर्थं कुर्वन्ति? तदा भगवान् तत् वदति कि तत्र काम क्रोध इति शत्रुद्वयमस्ति। तर्हि काम अस्ति, अतः क्रोधः अपि आगच्छति, प्राप्यते न प्राप्यते, आणि तदा तस्य उपरि बुद्धिः अस्ति। तर्हि मनः अस्ति, मनः चञ्चलमस्ति, मनसा विकाराः एते सर्वे, काम क्रोध कुत्र कुत्र वसति, तेषां वसतिस्थानमस्ति इन्द्रियाणि तथा मन, तत्र ते वसन्ति। तर्हि तस्य तेषाम् उच्चाटनम् आवश्यकमस्ति, अतः तत्र नियन्त्रणम् आवश्यकम्। यदि तस्य नियन्त्रणं न भवति तर्हि पापम् आचरति मनुष्यः। किमर्थम्? इन्द्रियाणां पृष्ठतः धावति, इन्द्रियाणां विषयाः तु सन्ति एव, तर्हि तेषां प्राप्त्यर्थं तेषाम् आपूर्तिः भवेत्, अतः पुनः पुनः तत्र ध्यानं भवति, चिन्तनं भवति, तेन न प्राप्यते, क्रोधः भवति, सम्मोहः। तर्हि एतत् सर्वं काम तथा क्रोध एतत् शत्रुद्वयमस्ति, तेन एव सर्वं भवति। पुनः लोभ, तेनापि लोभः भवति, काम क्रोध लोभ, एतेन एतत् सर्वं, एतेषां नाशः आवश्यकः, अन्यथा एतत् न शक्यं। किन्तु एतेषां नाशं कर्तुं कथं नाशः करणीयः? तर्हि प्रथमं द्रष्टव्यं तेषां स्थानं किं, कुत्र वसन्ति, तर्हि ते इन्द्रियेषु वसन्ति। यथा वयं ऑपरेशन सिन्दूर मध्ये वयं किं कृतवन्तः, ऑपरेशन सिन्दूर मध्ये अस्माभिः दृष्टं किं, हे आततायिनः कुतः आगच्छन्ति, कुत्र वसन्ति, तत्र नाशः करणीयः। अतः केवलं तेषां यत् स्थानम् अस्ति, निवासस्थानं, ट्रेनिंग कैंप, तत्र एव आघातः कृतः। एते अपि काम क्रोध इति अपि आततायिनः, तेषां निवासस्थानम् अस्ति इन्द्रियेषु, अतः इन्द्रियाणां नियन्त्रणम् आवश्यकम्, इन्द्रियेषु बम्बार्डिंग आवश्यकं, तदर्थं तेषां नियन्त्रणम् आवश्यकम्, अतः मनसः नियन्त्रणम् आवश्यकम्। एतत् किमर्थं? तर्हि मनसः पुरे बुद्धिः महत्त्वपूर्णा अस्ति, बुद्धेः पर पुनः सः परमात्मा अस्ति, तस्य चिन्तनं यदि कुर्मः, बुद्धिः स्वतन्त्रा नास्ति, बुद्धिः तु तस्य अधीना एव अस्ति। एतद् यदि वयं जानीमः तर्हि भगवतः स्मरणं यदि वयं नित्यं कुर्मः तर्हि बुद्धिः अपि स्थिरा, तेन मनसा अपि नियन्त्रणं, तेन इन्द्रियाणामपि नियन्त्रणं, तेन कामक्रोध इति सर्वं नियन्त्रितं भवति, तेन एतत् सर्वं एषः यः शत्रुः अस्ति, दुरासदं शत्रुं, एतत् नियन्त्रणं कृत्वा बुद्धेः परं, तस्य कृते बुद्धेः परं यत् परमात्मा अस्ति तस्य चिन्तनं करोतु, तेन एव एतस्य शत्रोः नियन्त्रणं शक्यमस्ति इति अन्ते उक्त्वा, पुनः मध्ये एकः प्रश्नः आगच्छति, धर्मः तु महत्त्वपूर्णः अस्ति, कर्मसिद्धं कर्म तु करणीयमेव, किन्तु युद्धमिव भयाणम् इति भयङ्करं कर्म एव किमर्थं, घोरं कर्म किमर्थम्? अन्यदपि कर्म कर्तुं शक्यते, पाठनं, शिक्षणं, शेती, एतत् सर्वमपि योग्यमस्ति, तत्रापि कर्तुं शक्यते, सुलभानि कर्माणि बहूनि सन्ति, एतदेव कर्म मया किमर्थं करणीयम्? अतः सः अपि विषयः आगतः, श्रेयान् सदर्वो विगुणः, एतस्य श्लोकस्य अत्र किमर्थं प्रयोजनं? तर्हि भगवान् वदति कि प्रत्येकं जनस्य कृते कर्म नियतं कृतमस्ति मया, तस्य गुणानुगुणं, तर्हि एतत् सर्वं स्वधर्मे सत् परधर्मा उत्तमा यद्यपि भासते तथापि न करणीयः, स्वधर्मे निधनमपि श्रेयः। यदा युद्ध क्षत्रियः अस्ति, सैनिकः अस्ति, अतः तस्य कृते नियतं कर्म तदस्ति, सः यद्यपि पश्यति शिक्षकः तु उत्तमः, तस्य कृते किमपि एतत् नास्ति, तत्कर्म तु बहु उत्तमं, तादृशं चिन्तनं तेन न करणीयं। मम कृते एतदस्ति, मम धर्मः एषः, तर्हि स्वधर्मे निधनं श्रेयः। अतः सः अपि श्लोकः तत्र आगतः। प्रत्येकं श्लोकः किमपि तु तत्र किमर्थम् आगतः इति अपि महत्त्वपूर्णमस्ति। अस्तु, भवती तु सम्यक् उक्तवती सर्वं,
किञ्चिदहम् अधिकं मया किञ्चित् तु योजनीयमेव इति नियमः, अतः किमपि उक्तवान्। अस्तु, अग्रे। सम्यक्। नमो नमः महोदय। हा अहं प्रयत्नं करोमि। हा हा करोतु। चतुर्थे अध्याये प्रथम श्लोके भगवता सूर्याय दत्तस्य योगस्य महत्त्वम् अवदत्। हा सः योगः कालान्तरेण नष्टः इति अपि उक्तवान्। त्वं म्हणजे भगवान् वदति, त्वं मम भक्तं तथा मित्रः असि, अतः अहं यः योगः त्वं वदामि। तदनन्तरं भगवान् स्वस्य जन्मस्य तथा अर्जुनस्य जन्मस्य रहस्यं कथयति। भगवान् कदा अवतारं गृह्णति? भगवान् कथयति, यदा धर्मः क्षीणः भवति तथा अधर्मस्य वृद्धिः भवति, तदा भगवान् साधूनां रक्षणाय तथा दुष्टानां विनाशाय धर्मस्य संस्थापनायै अपि अवतारं गृह्णति। भगवान् कथयति, मम जन्म तथा कर्म सुदिव्यम् अस्ति। यः तत्त्वतः जानाति सः माम् आप्नुयात्। भगवान् कथयति, मया गुणकर्मानुसारेण 4 वर्णानि निर्मिताः। अस्मिन् अध्याये भगवन्तं कर्म किम् अकर्म किम् इति ज्ञापयति। कर्मस्य अकर्मस्य ज्ञापनम् आवश्यकं हि यस्मात् बुधाः अपि मोहिताः भवति। यः मनुष्यः ममता स्नेह कामना रहित कर्माणि कुर्वन् अस्ति, सः कस्यापि कर्मस्य बन्धनं न पतति। अस्मिन् अध्याये भगवता चतुर्विधाः यज्ञस्य महत्त्वं कथयति। उदाहरणार्थं द्रव्ययज्ञ, तपयज्ञ, ज्ञानयज्ञ, स्वाध्याययज्ञ। किन्तु भगवतः स्पष्टतया वदन् अस्ति, ज्ञानयज्ञः परं तपः। एते सर्वे यज्ञाः वेदेषु उल्लेखिताः सन्ति। यज्ञानन्तरं त्यक्तामृतः अवशिष्टः यः अमृतः अनुभवन्ति, ते नित्य परब्रह्मं परमात्मं प्राप्नुयन्ति। सर्वे कर्माणि मन इंद्रिय तथा शरीराणि क्रियते। यः सर्वाणि एते सर्वाणि कर्माणि सर्वेषां जनानां सर्वाणि कर्माणि ज्ञाने परिसमाप्यते। यदि एतत् ज्ञानं त्वं प्राप्तुम् इच्छसि, तर्हि ज्ञानिनां सेवा कृत्वा प्रणिपातेन विविधानि प्रश्नान् पृष्ट्वा त्वम् एतत् ज्ञानं प्राप्तुं शक्नोषि। यथा अग्निः काष्ठान् भस्मसात् कुरुते, तथा ज्ञानयुक्त कर्मः सर्वकर्मबन्धनं भस्मसात् कुरुते। ज्ञानवत् श्रेष्ठ किमपि नास्ति। अतः ज्ञानखड्गेन बुद्धौ उत्पन्नं स्वस्य अविद्याया नाशं कृत्वा युद्धाय युज्यस्व। मराठीत लिहिलेलं संस्कृत मध्ये ट्रान्सलेट केलंय आणि एवढंच आलंय मला। सम्यक् सम्यक्, उत्तमः प्रयत्नः। प्रयत्नः उत्तमः। किञ्चित् प्रयत्नेन अग्रे भाषाशुद्धिः भविष्यति। पुनः ईदृशं न करणीयं। मराठी मध्ये लिखित्वा यदि अनुवादं कुर्मः तदा सम्यक् न भवति। चिन्तनमेव संस्कृतेन भवेत्। यदि वयं चिन्तनमेव संस्कृतेन कुर्मः तर्हि एव सर्वं धाराप्रवाहेण वक्तुं शक्नुमः। तत्र प्रयत्न करेन। भाषाशुद्धिः अपि आवश्यकी अस्ति। एकनिमेषः। कर्मस्य न भवति, सर्वेषाम् एषः दोषः भवति।
भवत्याः एव न कर्मणः पाहिजे होतं, कर्मणः पाहिजे कर्मणः होतं. सॉरी सॉरी. कर्मन् इति प्रातिपदिकमस्ति, कर्मणः इति भवति। पुनः जन्म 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 अस्ति तत्र, जन्मनः जन्मस्य न भवति, जन्मन् इति अपि, जन्म जन्मनि जन्मानि इति रूपाणि भवन्ति। अतः जन्मस्य अपि न भवति, कर्मस्य अपि न भवति, कर्मणः जन्मनः। क्षम्यतां क्षम्यतां. न न अहं केवलं वदामि इति दोषदर्शनार्थं न वदामि, तत्र परिष्करणम् आवश्यकम्, अतः न वदामि। भवत्याः एव आमाम्. दोषः इति न, सर्वे बहूनां जनानाम् एते दोषाः भवन्ति एव। पुनः किम् अस्ति, अस्माकं जिह्वास्खलनमपि भवति, ज्ञात्वा अपि केचन जनाः दोषान् कुर्वन्ति, ते न बलेन न कुर्वन्ति, भवति एव दोषाः भवन्ति तादृशमेव। केचन दोषाः अज्ञानेन भवन्ति, केचन दोषाः ज्ञात्वापि जिह्वास्खलनेन भवन्ति इति अपि अस्ति एव। अस्तु, तर्हि एतत् प्रयत्नेन, अतः एव प्रयत्नः करणीयः, उत्तमः प्रयत्नः। यदि वयं प्रयत्नमेव न कुर्मः तर्हि कथम् अग्रे अस्माकं दोषान् अपि न जानीमः। प्रयत्नं यदि कोऽपि न करोति तर्हि अग्रे कथं गन्तुं शक्नोति। प्रयत्नः तु निश्चयेन करणीयः, उत्तमः प्रयत्नः, श्लाघनीयः। अस्तु, तर्हि किञ्चित् पुनः मया किमपि तु योजनीयम्, एकनिमिषम्। अहम् आदौ किम् उक्तवान्, प्रत्येकं श्लोकस्य सन्दर्भः महत्त्वपूर्णः अस्ति। असम्बद्धं किमपि न आगच्छति अत्र। सन्दर्भेण विना किमपि समयः अस्ति, जल्पनं कुर्मः, तादृशं नास्ति। किमपि विषयं स्वीकृत्य वा कोऽपि विषयः कथञ्चित् आगच्छति, तादृशं नास्ति। प्रत्येकं विषयस्य कृते महत्त्वपूर्णमस्ति। अतः चतुर्थे अध्यायः प्रारम्भः भवति, एषः योगः कीदृशः, अहं तस्यापि किमपि तु नियोजन हेतुः अस्ति। कः हेतुः? तर्हि सः एतत् दर्शयितुम् इच्छति, केवलं भवतः समाधानार्थं न वदन् अस्मि। अत्र युद्धम् आवश्यकं, युद्धे भवतः सहभागः आवश्यकः, अतः कथञ्चित् भवतः एतत् समाधानं कर्तुम् अहं न उक्तवान्। मम कथने सन्दर्भः अस्ति, केवलम् अद्य न वदामि, एषः कर्मयोगः न अद्य एव न निर्मितः, पुरातन एव अस्ति, एतत् सन्दर्भः। पुनः यथा अहम् उक्तवान्, किमपि यदि वयं सैन्टिफिक् पेपर् लिखामः तर्हि वयं किमपि तु सन्दर्भं दद्मः, रेफरेन्सेस्। तथा भगवान् अत्रापि स्वस्य कथने अपि रेफरेन्स् ददाति। अहं वदामि, श्रीकृष्णः वदामि इति न, तस्य कृते अपि सः अपि रेफरेन्स् ददाति। वयं के, वयमपि अहं वदामि अतः न, पुणेकरः वदति अतः योग्यमिति न। सन्दर्भः आवश्यकः। तर्हि श्रीकृष्णः अपि वदति अतः सर्वात् योग्यमिति न, श्रीकृष्णः अपि सन्दर्भं रेफरेन्स् ददाति। अतः प्रथम एते 5-6 श्लोकाः तदर्थम् आगताः। अद्य एव अहं न वदामि एतत् सर्वम्, एतत् पुरा एव प्रसिद्धम् अस्ति, जर्नल् मध्ये आगतमस्ति, आदौ एव पब्लिश्ड् अस्ति सर्वं, किं पुरातनकालतः। अतः ते सर्वे प्रथमाः श्लोकाः ये सन्ति ते तदर्थं सन्ति। अनन्तरम् एतत् कर्म करणीयमिति एव। तर्हि पुनः भगवान् केवलं स्वस्य सन्दर्भं दातुमेव, सन्दर्भं रेफरेन्स् केवलं ददाति इति न, पुनः अहं न केवलं वदामि, अहं स्वयं करोमि अनन्तरं वदामि इति अपि महत्त्वपूर्णमस्ति। अहं केवलं मी सांगतो तसं करा हो, मी करतो तसं करू नका असं नाही, मी स्वतः तसंच करतोय आणि तसंच तुम्ही पण करा, हे सांगण्यासाठी प्रथम आदर्शं स्वतः। अतः प्रथमं सः वदति कि अहमपि तत् पुनः पुनः करोमि, मम कृते तु जन्म न आवश्यकं, मम कृते किमपि न आवश्यकं, तथापि अहमपि कर्म करोमि।
मी तुला नुसतं अहं केवलं न वदामि अन्येषां कृते कर्म तु करणीयमेव कर्म अत्यावश्यकम् इति केन तानाजी भवेत् किन्तु प्रतिवेशिनः गृहे भवेत् मम गृहे न भवेत् तादृशं न मया प्रथमं करणीयम् अनन्तरम् अन्येषां कृते वक्तुं मम अधिकारः भवति इति दर्शयितुं स्वयम् अहमपि उदा जन्म जन्म पुनर्जन्म एक हा क्षम्यताम् अहं तु साक्षात् परमात्मा मोक्ष इति मम कृते किम् अहमेव आम् मोक्षं तथापि अहमपि मम कृते आवश्यकं नास्ति तथापि अहं पुनः पुनः जन्म प्राप्नोमि किमर्थं प्राप्नोमि तर्हि धर्मस्य रक्षणार्थं पुनः पुनः एतत् सर्वम् अहं करोमि अतः अहमपि तत् सर्वं करोमि इति पुनः एषा विषयापि किमर्थम् आगता चातुर्वर्ण्यं मया सृष्टगुणकर्मविभागशः तर्हि तत्र स्वस्य यद्यत् कर्म अस्ति तस्य विषये अपि सः एतत् कर्म मया किमर्थं कृतम् एतदपि सः वदति पुनः परित्राणाय साधूनां तथा पुनः द्वितीयं कर्म अस्ति वर्णानां निर्माणं तदर्थं तदपि अहं किमर्थं कृतवान् एतत् सर्वं मम कृते तस्य मम कर्मणा पृष्ठतया बुद्धिः महत्त्वपूर्णा अस्ति इति अहं द्वितीये अध्याये उक्तवान् तदेव मम बुद्धिः कीदृशी अस्ति एतत् कर्म यत् अहं करोमि तद् मम कर्मणः पृष्ठतः मम बुद्धिः कीदृशी अस्ति तदपि तद् दर्शयति वदति कि मम एतत् सर्वं मया कृतं किमर्थं कृतं परित्राणाय साधूनाम् एतत् सर्वं कृतम् ईदृशी मम बुद्धिः अस्ति अतः एतानि कर्माणि न लिम्पन्ति मां न लिम्पन्ति अहमपि कर्म कृत्वा अपि तस्य अकर्म भवति मम अपि एतदृशम् एतत् स्वस्य उदाहरणं दत्त्वा अनन्तरं वदति न केवलम् अहम् अनन्तरं ये जनाः आगतः तैः अपि तादृशं कर्म कृतमस्ति पूर्वैः तर्हि भवान् अपि तादृशं यथा तैः कृतं यत् कर्म अस्ति फलाशां त्यक्त्वा नियतं कर्म यदस्ति यथा तैः कृतं भवान् अपि तथैव करोतु तेन भवतः कृते अपि कर्मणः बन्धनं न भविष्यति अतः तत् कर्म कृत्वा अपि मोक्षार्थं तस्य अवरोधः न भवति पुनः एतत्तु अभवत् किन्तु कर्मणः अकर्म भवति तत् एतस्य कर्म किम् अकर्म किम् एतदपि ज्ञातुम् इच्छति अर्जुनः अर्जुनस्य एषा सम्भ्रमा तु भवेत् एव इति तस्य मनसि आगच्छति अतः सः शीघ्रं वदति तस्य विषये एतत् कर्म किम् अकर्म किम् तर्हि कर्मणः प्रकाराः के तद् प्रथमं जानातु तेन एव यदा कर्मणः अकर्म भवति तदा एव रोदनं मोक्षार्थं रोदनं न भवति किन्तु अतः यद् काम्यकर्म अस्ति निषिद्धं कर्म तु त्यजनीयमेव काम्यकर्म अपि न पूर्णतया त्यजनीयं किन्तु फलाशा एव त्यजनीया एतत् सर्वम् उक्त्वा तदर्थं यज्ञार्थं यद्यत् कर्म क्रियते तत् कर्म तस्य अकर्म भवति तस्य बन्धनं न भवति अतः यज्ञानां प्रकारः यज्ञ इत्युक्ते किं तर्हि तत्र केवलं यज्ञ इत्युक्ते एकमेव चित्रम् अस्माकं पुरतः ऋषिमुनिनः तत्र यज्ञकुण्डं तथा आहुति तादृशं नास्ति इति स्पष्टीकर्तुं भगवान् वदति सर्वत्र यद् सृष्टिमध्ये वयं पश्यामः तत् सृष्टियज्ञः एव तत्र सर्वे यज्ञाः एव सन्ति तत्र द्रव्ययज्ञः एषः द्रव्ययज्ञः कर्मयज्ञः वाग्यज्ञः तादृशाः बहवः यज्ञाः सन्ति तर्हि यज्ञार्थं यद्यत् कर्म क्रियते तत्र भावना यद् भवेत् कि अहम् एव यज्ञार्थम् एतत् कर्म करोमि यज्ञ इति मम कृते अत्यावश्यकं मम धर्मः मम नियतं कर्म अतः तत्र फलाशां त्यक्त्वा तत् कर्म यदि क्रियते
तदा किं भवति स ब्रह्मयज्ञः एव भवति ब्रह्मयज्ञः इत्युक्ते तदर्थं किम् आवश्यकमस्ति ज्ञानम् आवश्यकमस्ति केवलं कर्म न कर्मणा पृष्ठतः बुद्धेः कृते ज्ञानं भगवतः ज्ञानं भगवतः स्वरूपं तद् आवश्यकमस्ति एतत् सर्वं ब्रह्मतत्त्वमेव अस्ति मूलतः तद् यद्यत् मम कृते कार्यं दत्तमस्ति केन दत्तमस्ति तद् ब्रह्मतत्त्वेन एव दत्तमस्ति परमात्मना एव दत्तमस्ति परमात्मा अस्ति तर्हि यः परमेश्वरः अस्ति तेन परमेश्वरेण एव मम कृते नियतं कृतमस्ति अतः तत्कर्म यदा अहं करोमि तर्हि एषः यज्ञः एव एषः ब्रह्मयज्ञः किमपि कार्यं किमपि कर्म तद् ब्रह्मयज्ञः इति विचिन्त्य यदि कुर्मः तर्हि एतत् किं यदि यज्ञ किमर्थं कुर्मः देवता प्रसन्ना भवेत् मम देवता का ब्रह्म तर्हि ब्रह्म इति तस्य कृते करणीयं कः करोति अहं करोमि अहम् इत्युक्ते अहं ब्रह्मास्मि मम शरीरे अपि क्षेत्ररूपेण ब्रह्मा एव अस्ति अतः यः करोति सः अपि ब्रह्म यस्य कृते करोति सः अपि ब्रह्म तत्र यत् कर्म अहं करोमि तदपि ब्रह्म एव अतः तद् यत् आहुति यदि वयं किमपि वयं त्यजामि तत्र इदं न मम इति उक्त्वा त्यजामः हवनं कुर्मः तत् हवि इति अपि ब्रह्म तस्य साधनमपि ब्रह्म ब्रह्मा एव मम कृते एतत् सर्वं ददाति अतः एतत् साधनमपि ब्रह्म अथवा दर्वी अपि ब्रह्म हवि अपि ब्रह्म यद् सर्वं ब्रह्म इति भावः यदा भवति तेन भावेन यदा किमपि कुर्मः तर्हि सः यज्ञः ब्रह्मयज्ञः एव भवति सः ज्ञानयज्ञः भवति ज्ञानयज्ञः सर्वेषु यज्ञेषु श्रेष्ठः अन्ये अपि यज्ञाः सन्ति कर्म प्रत्येकं कर्म यज्ञः एव किन्तु तत्र द्रव्ययज्ञः केचन उक्तवान् तर्हि इन्द्रियाणां नियन्त्रणम् इति अपि सर्वं यज्ञमेव तर्हि एतत् सर्वं प्राणायाम इति अपि यज्ञः आहुति प्राणस्य अपानस्य इति सर्वं कृत्वा ये सर्वं कुर्वन्ति तद् यज्ञः आणि यज्ञः करणीयः एव यज्ञस्य कृते यज्ञं कृत्वा किमपि यज्ञम् इत्युक्ते यद् नियतं कर्म दत्तमस्ति तद् नियतं कर्म यदा मनुष्यः करोति तदा तस्य भावः कीदृशः भवेत् ब्रह्मणा कृते ब्रह्मणा दत्तम् एतत् सर्वं भावेन तद् यज्ञं यदि क्रियते तर्हि तद् ज्ञानयज्ञः भवति स श्रेष्ठः यज्ञः भवति तेन तस्य बुद्धेः ज्ञानं भवति अनि यदा बुद्धेः ज्ञानं भवति तर्हि यद्यत् आदौ कृतं कर्म अस्ति तत् कर्म तस्य नष्टं भवति कर्म नष्टं भवति इत्युक्ते कर्मणः बन्धनं गच्छति मोक्षाय सिद्धं भवति अतः किम् आवश्यकं यदि कर्मणः अकर्म करणीयमस्ति तर्हि किम् आवश्यकमस्ति तस्य नष्टं कर्तुं तस्य हत्यां कर्तुं साधनम् इत्युक्ते आसीना आवश्यकी तर्हि आसीन इत्युक्ते तलवार कीदृशी शस्त्रं किं तर्हि एकं शस्त्रमस्ति ज्ञानशस्त्रं ज्ञानमिति एव शस्त्रं यदि ज्ञानं भवति बुद्धेः तर्हि बुद्धिः समा भवति समया बुद्ध्या यद्यत् क्रियते तदा कर्म एव भवति अतः तस्य हत्या इति तर्हि सर्वं संशयमेव गच्छति संशयः कीदृशः संशयः एतत् मया कृतं कर्म तस्य बन्धनं भवेत् वा न भवेत् वा इति सर्वं यत् संशयमेव गच्छति केन तर्हि ज्ञानेन गच्छति अतः ज्ञानसच्छिन्न संशयम् इति भवतु इति भगवान् वदति तेन मोक्षार्थं किम् अवरोधः न भवति अतः चतुर्थे अध्याये तर्हि तृतीये अध्याये कर्म अत्यावश्यकं किं कर्म करणीयं कथं कर्म करणीयं तदर्थं चतुर्थः अध्यायः पुनः स्वस्य उदाहरणं दत्त्वा एतत् चतुर्थः अध्यायः भवति उत्तमं भगिन्या भवत्याः अपि प्रयत्नः उत्तमः एतत् किंचित तुमच्या इतकं काय म्हणतात त्याला सुगम आणि छान संस्कृत बोलणं मला तर स्वप्नवत आहे न तत्तु शक्यमस्ति प्रयत्नेन अभ्यासेन तु कौन्तेय मामिच्छाप्तुं धनञ्जय अभ्यासः आवश्यकः पुनः पुनः अभ्यासेन एतत् सर्वं शक्यमस्ति करते प्रयत्न करते नक्की पुनः न केवलं भाषा तत्र किमस्ति बिन्दोः अपि महत्त्वपूर्णं बिन्दूनां चयनम् इति अपि नियोजनं वा
रचना बिन्दूनां रचना अपि महत्त्वपूर्णा अस्ति आमाम् मुद्देसूद मराठीत ज्याला आपण म्हणतो मुद्दा काय तो समजून सांगून त्याचं विस्तार हे महत्त्वपूर्ण आहे. नुसतं भाषाशुद्धी तर आवश्यकी किन्तु केवलं भाषाशुद्ध्या एव विषयः स्पष्टः न भवति. विषयं स्पष्टीकर्तुम् एतदपि महत्त्वपूर्णमस्ति. किमर्थम् एषः विषयः आगतः मूले चिन्तनम् आवश्यकम् आमाम् अस्तु अग्रे अग्रे कः सम्यक् एषः उत्तमः प्रयत्नः सर्वैः कृतः. अग्रे अहं वदामि पुरुषोत्तम पाठक महोदय अस्ति न षष्ठो न पञ्चमोऽध्यायः न योग्यम् अहं वदामि हा सुनीता तत्ते भगिनी चतुर्थानन्तरं पञ्चमोऽध्यायः अहं प्रयत्नं करोमि वीडियो पञ्चमे चालयतु अध्याये वीडियो चालयतु पञ्चमे अध्याये अर्जुनः कृष्णाय अपृच्छत् सन्न्यासं कर्मणं पुनः योगः च संशसि तयोः मध्ये कः श्रेयस्करः अस्ति इति अर्जुनस्य प्रश्नः. तस्य शङ्कायाः निराकारणार्थे भगवान् अवदत् सन्न्यासः तथा कर्मयोगः च द्वौ अपि मोक्षप्रदौ अस्ति. सांख्य तथा योगः पृथक् नास्ति. तयोः मध्ये एकस्य आचरणेन मानवः उभयोः अपि फलं प्राप्नोति. सांख्ययोगी यत् स्थानं प्राप्नोति तत् स्थानं योगी अपि प्राप्नोति. संन्यासयोगेन साधकाः दुःखम् आप्नोति किन्तु योगयुक्तः शीघ्रं ब्रह्म प्राप्नोति. ज्ञानम् अज्ञानेन आवृत्तं भवति. तत्कारणेन सर्वे अपि जन्तवः मोहम् उपगच्छति. यस्य अज्ञानम् आत्मनः ज्ञानेन नष्टं भवति ततः तस्य तद् ज्ञानं सूर्याय सम प्रकाशयति. यः ब्रह्मविद् ब्रह्मणि स्थितः अस्ति यस्य बुद्धिः स्थिरा अस्ति सः असम्मूढः प्रियं लब्ध्वा न सन्तुष्येत् अनिष्टं प्राप्यम् अपि न उद्विजेत्. ज्ञानम् अज्ञानेन आवृत्तं भवति. तत्कारणेन सर्वे अपि जन्तवः मोहम् उपगच्छति. यस्य अज्ञानम् आत्मनः ज्ञानेन नष्टं भवति ततः तस्य तद् ज्ञानं सूर्याय सम प्रकाशयति. प्राक् शरीर विमोक्षणात् यः कामक्रोधोद्भवं वेगं जेतुं शक्नोति सः एव सुखी नरः. यः कामक्रोध वियुक्तः भवति यस्य मनः स्वस्य स्वाधीनः अस्ति येन परमात्मा परब्रह्मणः आत्मज्ञानं प्राप्नोति तेषां सन्न्यासिनां ब्रह्मनिर्वाणं सर्वतः अपि विद्यते. यस्य सर्वपापं नष्टं भवति संशयं ज्ञानस्य सहायेन छिन्नं भवति. यः यतात्मानः अस्ति सः ब्रह्मनिर्वाणं लभते. यः ब्रह्मविद् ब्रह्मणि स्थितः अस्ति यस्य बुद्धिः स्थिरा अस्ति सः असम्मूढः प्रियं लब्ध्वा न सन्तुष्येत् अनिष्टं प्राप्य अपि न विषीदेत्. यस्य बुद्धिः विद्याविनय संपन्ने ब्राह्मणे गविहस्तिनि शुनके च तथा चाण्डाले च समः अस्ति सः पंडितः सर्वेषां कृते समानदृष्टयः अस्ति. इति मम अस्तु सम्यक् योग्यं. किन्तु यथा उक्तवान् प्रथमं विषयः किमर्थम् आगतः तत्र उपस्थापनं महत्त्वपूर्णमस्ति. तर्हि प्रथमं पञ्चमोऽध्यायस्य प्रारम्भः कः किमर्थम् एतत्. तर्हि प्रथमं तु द्वितीयाध्याये बुद्धिः महत्त्वपूर्णा कर्मणः पृष्ठतः तर्हि बुद्धिः एव महत्त्वपूर्णा इति उक्त्वा तृतीयाध्याये कर्म अत्यावश्यकमिति उक्तवान्. कर्म तु करणीयमेव. एतदुक्त्वा पुनः चतुर्थे अध्याये पुनः अन्तपर्यन्तं पुनः भगवान् किं वदति बुद्धि ज्ञानं केवलं बुद्धिः न ज्ञानमपि महत्त्वपूर्णम्.
क्षम्यतां पुनः 4थे अध्याये पुनः एकवारं ज्ञानं महत्त्वपूर्णमस्ति। ज्ञानमस्ति तर्हि कर्मणः सर्वं नाशाय एव भवति। अतः कर्मणा नाशाय एव करणीया तु प्रथममेव कर्मसन्न्यासं कृत्वा सन्न्यासं संसार कर्म कदा शक्यते कर्म आवश्यकं कदा भवति संसारे तिष्ठामः तदा एव कर्म आवश्यकं भवति। यदि संसारस्य त्यागम् एव कृत्वा सन्न्यासं स्वीकृत्य वनं गत्वा भगवतः चिन्तनं नित्यं कुर्मः ज्ञानस्य विषये तर्हि ज्ञानं महत्त्वपूर्णं कर्म किमर्थम् एषः पुनः विषयः आगतः। तर्हि अर्जुनस्य सम्भ्रमः अरे भवान् एकवारं वदति कर्म करणीयं द्वितीयं वदति पुनः सन्न्यासः महत्त्वपूर्णः ज्ञानार्थं सन्न्यासः महत्त्वपूर्णः तर्हि किं करणीयम् एकं तु वदतु भोः सन्न्यासः इत्युक्ते कर्मसन्न्यासः करणीयः वा ज्ञानार्थं वा कर्म करणीयमेव किमपि तु भवान् पुनः पुनः भिन्नं भिन्नं वदति आदौ बुद्धि महत्त्वपूर्णं वदति अनन्तरं ज्ञानं महत्त्वपूर्णं वदति अनन्तरं पुनः कर्म महत्त्वपूर्णं वदति कर्म तु करणीयमेव वदति पुनः कर्मणा नाशाय एव भवति ज्ञानेन अतः ज्ञानं महत्त्वपूर्णं वदति कदा तु ज्ञानं महत्त्वपूर्णं वदति कदा तु कर्म महत्त्वपूर्णं वदति तर्हि कर्मसन्न्यासः करणीयः वा न करणीयः इति एकं सम्यक् रीत्या वदतु भोः इति अर्जुनस्य कथनम्। एतेन मार्गेण अपि मोक्षप्राप्तिः भवति एतेन मार्गेण अपि मोक्षप्राप्तिः भवति तर्हि किं करणीयं किमपि तु आदेशं ददातु इति सः प्रश्नः। तदा भगवान् वदति कर्मसन्न्यासः इति न अयोग्यः एव कर्म तु करणीयमेव यदि अहम् उक्तवान् तद् मम कथनं तु इदानीमपि अस्ति अहं तत्र दृढः अस्मि किन्तु तत् कर्म कथं करणीयम् इति विषये अपि अहम् उक्तवान् तत्र भवतः ध्यानं नासीत् इति। तर्हि सन्न्यासः इत्युक्ते कर्मसन्न्यासः न केवलं फलाशः सन्न्यासः इति महत्त्वपूर्णः अस्ति। अतः यः संसारे स्थित्वा संसारं न त्यक्त्वा अत्यक्त्वा संसारे एव स्थित्वा कर्म करोति किन्तु कर्मयोगम् आचरति सः सन्न्यासी एव तत्र भेदः एव नास्ति। सन्न्यासी इत्युक्ते केवलं कषायवस्त्रं धारयित्वा संसारं त्यक्त्वा वने गत्वा केवलं यः करोति सः एव सन्न्यासी न एषः कर्मयोगी अपि सन्न्यासी एव तत्र भेदः एव नास्ति इति वदति। तर्हि कर्मयोगः अतिश्रेयस्करः तत्र सन्न्यासः इत्यपि शक्यः अस्ति अशक्यः नास्ति। संसारत्यागं कृत्वा वनं गत्वा केवलं भजनं कीर्तनं चिन्तनं ज्ञानप्राप्त्यर्थम् एतदपि एकः मार्गः अस्ति तेनापि शक्यते। किन्तु इदानीं मम स्पष्टं पृच्छति किल किं करणीयम् अतः वदामि एते मार्गद्वयम् अहं पुरा मुक्तमस्ति किन्तु यः कर्मयोगः अस्ति संसारे स्थित्वा नियतं कर्म ब्रह्मयज्ञरूपेण यः करोति यः कर्मयोगं करोति सः महत्त्वपूर्णः अस्ति तदेव आचरणीयम्। आणि तस्य कृते यदि सम्भ्रमः अस्ति यः केवलं ज्ञानप्राप्त्यर्थं सन्न्यासं स्वीकृत्य करोति तस्य कृते मोक्षः उत्तमः भवति मम कृते न भवति इति न। यः संसारे स्थित्वा कार्यं करोति सः अपि सन्न्यासी एव अस्ति। सन्न्यासी जनस्य कृते यद्यत् प्राप्यते तत्तत् सर्वम् एतस्य कृते अपि प्राप्यते। तस्य अतः तस्य वर्णनम् आदौ अनन्तरं तो सः करोति किं कथं योगी कर्मयोगी तस्य आचरणं कथं भवति एतत् सर्वम् अग्रे तस्य वर्णनं करोति। सः यः कर्मयोगी अस्ति सः सर्वं कर्म कृत्वा अपि चिन्तयति एतत् कर्म केवलम् अहं कर्म कुर्वन् अस्मि तथापि तत्र तस्य आसक्तिः नास्ति किमपि तु तेन तस्य बन्धनं न भवति। यद्यद् अहं करोमि अहं श्वासनं करोमि अहं खादनं करोमि एतत् सर्वं अहं करोमि तद् भगवता दत्तं कार्यम् इति भावेन अहं करोमि इति यदि सः करोति तर्हि तत् तेन यद्यद् योगिना कर्म कुर्वन्ति ते संगं त्यक्त्वा कुर्वन्ति तत्र स्वस्य आसक्ति ममत्वं नास्ति। अतः तस्य कृते अपि तेषां कृते अपि कर्मणः बन्धनं न भवति। तर्हि तादृशं तस्य वर्णनं कृत्वा भगवान् तत्र
एतद् दर्शयति कि तत्र भेदः एव नास्ति। सन्न्यासी इत्युक्ते केवलं यः वनं गत्वा एतत् करोति इति न, यः अत्र संसारे स्थित्वापि सर्वम् अत्र यत् तत्र सहति सोढुं शक्नोति सर्वम्, अत्र तस्य कृते अपि मोक्षप्राप्तिः भवति एव। तस्य एतत् सर्वं अत्यावश्यकं नास्ति। अत्र कर्मयोगः तु करणीयः। कर्मयोगे अपि मम उत्तमं मतमस्ति, कर्मयोगः प्रत्येकं जनेन आचरणीयः एव इति। तर्हि सः कर्मसन्न्यासी इत्युक्ते फलाशायाः सन्न्यासं यः करोति सः अपि सन्न्यासमेव करोति, सन्न्यासी एव इति। तत्र भेदः एव नास्ति इति पञ्चमः अध्यायः। अतः एषः विषयः आगतः। अस्तु, सर, प्रत्येक वेळेला आधीच्या अध्यायांचा सारामध्ये उल्लेख करायला पाहिजे का थोडा थोडा? सार म्हणजे प्रत्येक न सन्दर्भः किमर्थं मध्ये एव एषः विषयः किमर्थम् आगतः, तेन एव विषयः स्पष्टः भवति। अतः सारः यदि वदामः तर्हि तस्य उपस्थापनं, यदि इदानीं सर्वे ये प्रशिक्षणं यैः प्राप्तमस्ति, तत्र वयं किं कुर्मः, प्रत्येकं सम्भाषणशिबिरे यदि वयं बिन्दुं पाठयामः तर्हि कथं पाठयामः? प्रथमं ज्ञातात् अज्ञातं प्रति गन्तव्यमस्ति। यद् ज्ञातमस्ति तस्य प्रथमम् उच्चारणं कृत्वा अज्ञातं प्रति गन्तव्यं। नूतनविषयस्य प्रारम्भः यदा करणीयः अस्ति तर्हि प्रथमं किं ज्ञातमस्ति तद् उक्त्वा अनन्तरं तस्य आधारेण अज्ञातं प्रति गन्तव्यम्। अतः एषः विषयः मध्ये एव आगतः वा न, इदानीं किं किं ज्ञातमस्ति अर्जुनेन तस्य कृते उपस्थापनम्, अनन्तरम् अभ्यासः, अनन्तरं प्रयोगः इति क्रमेण तत्र गच्छन्ति। तथैव सर्वत्र गन्तव्यं। यः कोऽपि विषयं वदति तर्हि विषयस्य प्रथमम् उपस्थापनं, किं वक्तुम् इच्छामि इति प्रथमम् आवश्यकं। किमर्थं वक्तुम् इच्छामि एतद् उक्त्वा यदि सः वदति तर्हि तस्य स्पष्टं किं वक्तुम् इच्छति तत् स्पष्टीभवति, अन्यथा न भवति। अन्यथा केवलं वयं शृण्मः अनन्तरं अरे हे सांगायची इच्छा होती होय असं नंतर येतं। त्याच्या आधीच त्यांनी ते सांगितलं की लगेच आधीच तिथे हे सांगायचंय. नाही तर मला सांगायचंय काय हे कळायला 1 तास ऐकल्यानंतर अरे हे याला सांगायचं होतं. अस्तु, उत्तमं, प्रयत्नः उत्तमः, सम्यक्। अग्रे पुरुषोत्तम महोदय। नमो नमः महोदय। मम ध्वनि श्रूयते वा? श्रूयते। दूरस्थमाध्यमेन अहं चरणस्पर्शं कृत्वा मम किञ्चित् कथनम् आरम्भं कुर्मः। तर्हि षष्ठाध्याये किञ्चित् मन, बुद्धि, योगस्थिति, अंतिम योगिनाम् अंतिमम् अवस्था इति चिन्तनम् अस्ति। यथा भवान् उक्तं तत्र पूर्वाध्याये पञ्चमे अध्याये तत्र समापनं यः भवति तत्र अन्तिमं श्लोकः अस्ति। भगवान् तु सर्व यज्ञ तपसा जनानां तस्य भोक्ता अस्ति, सर्वभूतस्थ परमात्मा एव अस्ति। तत्र ज्ञात्वा भवान् शान्तिं प्राप्नोति इति तत्र कथयति। तत्पूर्वं किञ्चित् योगस्थितिः कः, योग कथं करणीयं तस्य स्पर्शं कृत्वा तत्र प्राणापान समौ कृत्वा नासाभ्यन्तरचारिणो एतद् उक्त्वा स्थगयति, किञ्चित् विस्तरेण न वदति। षष्ठाध्याये तस्य विस्तृतवर्णनम् अस्ति। योगः कः, योग कथं करणीयं, तस्य प्राप्तिः कः, तस्य फलं वा, योगिजनानाम् अन्तिमावस्था का भवति, तत्र तस्य चिन्तनम् अस्मिन् अध्याये अस्ति। प्रथमं तु अस्माकं मन तु तत्र दृश्य वस्तु नास्ति। तत्र ज्ञानयोगेन एवं तत्र प्रथमं तु वयं बाल्यकाले माता कथति
मन लावून अभ्यास कर. तत्र मन कः तो बालकाः भी न जानाति, परन्तु सः सम्यक् जानाति मन लावून अभ्यास इत्युक्ते अहं किञ्चित् अन्यत् किञ्चित् कार्यं न करोमि. तत्र अहं न पश्यामि किञ्चित् चित्र दूरध्वनि दूरचित्रं न पश्यामि, किञ्चित् केवलम् अभ्यासम् एव. तत् एव मन अस्ति. मन एकाग्रमनः कृत्वा सत्य काम्य सम्यक् कार्यं करोति चेत् तस्य परिणामः सुलभः भवति. अत्र मनविषये तु अस्माकं साहित्ये तत्र विपुलम् अस्ति. तत्र किञ्चित् अहम् उद्धृतं कर्तुम् इच्छामि. तो अमृता हुनी गोड नाम तुझे देवा, मन माझे केशवा काबा न घे. तत्र अनन्तरं वयं सर्वे यथा मनःपूतं समाचरेत्. बहूनां यः पर्यायः यदा अस्ति तत्र किञ्चित् सम्भ्रमः अस्ति, किं करणीयं वा एतेन मार्गं गच्छामि वा किञ्चित् अन्यमार्गं गच्छामि वा, सम्यक् अस्ति वा. तत् शास्त्र वा निर्णयः कः करणीयं, मनःपूतं समाचरेत्. मनःपूतं स्वस्य मनः कः वदति तस्य अनुसारेण निर्णयं वयं कुर्मः. तत्र तदनन्तरम् एक बहु प्रसिद्धः गीतमस्ति, माझिया मना जरा थांबना, तुझे चालण्यान मना मला वेदना. तर्हि तस्य मन तु सर्व वेगवान् मनोजवं. तस्य भूतले अन्य कोऽपि नास्ति, साधनं नास्ति तस्य मनोवेगेन धावति. अस्माकं मन तु बहु गूढः अस्ति. तत्येव अर्जुनस्य प्रश्नः अस्ति कि तस्य प्रश्नः अस्ति, हे कृष्णः, मन तु बहु चञ्चलम् अस्ति, बलवत् अस्ति, दृढम् अस्ति. तस्य एकाग्रतयाः यः योग कथं करणीयं तत्तु अशक्य एव. तद् अर्जुनस्य एषः प्रश्नः एव सम्यक् अस्ति. अस्माकं जने तत्र वयं प्रतिदिनं वयं तस्य अनुभूतिं करोति. तर्हि अत्र योगस्थितिः कः, सन्यासी कः, तत्र पञ्चमे अध्याये पर्यन्तं बहुवारं भगवान् कृष्णेन यस्य कथनम् अस्ति कि कर्मफलत्यागं करोति, कर्म तु करणीयम् एव, नियतं कुरु कर्म. कर्म तु क्षणमपि वयं कर्म कृत्वा न तिष्ठति. तर्हि कर्म तु आवश्यकमेव, परन्तु यथा अस्मिन् अध्याये योगस्थितिः कः, तत्र योगी कः भवति, सन्यासी कः. तत्र यः कर्म तु करोति परन्तु तस्य फलाशा त्यक्त्वा सर्वकर्मं करणीयं. तत्र बहुवारं भगवान् कथति. तत्र योगी ये जनाः अस्ति तस्य मनस्थितिः कः अस्ति, किं भावनेन ते कर्मं करोति. तत्र प्रथमं तु कर्मफलत्यागः करोति. तदनन्तरं तेन अस्मिन् अध्याये बहु उत्तमम् एक सूक्तिः अस्ति, उद्धरेत् आत्मनात्मानं नात्मानमो साधयेत्, आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः. यह प्रसिद्ध उक्ति अस्ति. तत् कथनं किम्, आत्मा एव स्वयम् अस्माकं मित्र अपि शत्रुः अपि. यदि मनसि दृढनिश्चयं भवति वा तस्य किञ्चित् तस्य इतरत्र मनस्य अटनं वयं किञ्चित् निरोधं कृत्वा
एकाग्रचित्तयः कर्म करोति तत् अस्माकं मनः तु मित्रम् एव। वयं सदा सर्वदा वयं आत्मविश्वासपूर्णः अस्माकं वर्तनं भवेत् इति अस्य तस्य सारः अस्ति। तदनन्तरं तर्हि अग्रे सः कथति योगस्थितिः का वा, योग करणीयं वा सम्यक्, तर्हि कथं वा, तर्हि वयं जानीमः आसन ध्यान धारणा प्राणायाम प्रत्याहार इति अष्टाङ्गयोगः अस्ति। तत्र प्रथमम् आवश्यकम् अस्ति स्थानं, कस्मिन् देशे तस्य योग प्राप्तुं शक्यते वा, कस्मिन् स्थाने वा अस्माकं गन्तव्यं वा। तत्र किञ्चित् वयं जानीमः इदानीं तु प्रत्येक गृहसङ्कुले क्लब् हौस् अस्ति किल, तत्र एक मेडिटेशन् हाल् बहु तस्य जाहिरात् वा विज्ञापनं भवति, विस्तीर्ण मेडिटेशन् हाल्। तत्र एक शिक्षकः अस्ति, तत्र पर्याप्त तत्र बहु जनाः इदानीं तु योगदिवसमपि अभवत्, तत्र शुल्कमपि बहु धनम् अपि अस्ति तत्र। योग अपि इदानीं तु फैशन् भवति, परन्तु तत् योगं न। योग अस्ति मनसः स्थितिः अस्ति, मानसिक स्थितिः एव योगः। वयं सर्वे जानीमः योगः चित्तवृत्ति निरोधः। चित्तवृत्ति यः सर्व मानसिक अवस्था अस्ति। अस्माकं मनस्य तस्य बहिनाबाई चौधरी अस्ति मराठा मध्ये, तस्य मनस् कृते सः एक अस्ति मन वढाय वढाय उभ्या पिकातले ढोर। तत्र मन तस्य किं करणीयं, तस्य बहु चञ्चलम् अस्ति तस्य तर्हि अग्रे अस्तु भगवान् अग्रे कथति यथा योगस्थितिः कः, योग कथं करणीयं वा। तत्र तु प्रथममस्ति स्थान योग, तत्र स्थानम् अपि कस्मिंश्चित् तीर्थस्थाने गत्वा, निर्जनस्थाने गत्वा, किञ्चित् कस्मिंश्चित् अरण्यवासः कृत्वा वा, किञ्चित् इदानीं पुराणकाले अस्माकं ऋषिमुनिः तत्र हिमालय पर्वते तत्र गुहा अस्ति बहवः, तत्र साधनां कुर्वन्ति। तत्र स्थानं तु एकान्तस्थानम् आवश्यकं। किमर्थं, तत्र मन तु चञ्चलम् एव। वयं तु इदानीम् किञ्चित् अहं कथनं तत्र मम हस्ते किञ्चित् पेन्सिल् अस्ति, पेन् अस्ति, तत्र अहं तत्र चालयामि। मन तु चञ्चलम् अस्ति। तत् कारणेन स्थानं बहु महत्त्वपूर्णम् अस्ति। तदनन्तरम् आसनमपि महत्त्वपूर्णमस्ति। आसनं तु तत् सुखदायकं भवति, न तत्र किञ्चित् क्लेशः न भवति। कथं यदा किञ्चित् तस्य आसने किञ्चित् कष्टः अस्ति, तर्हि यस्मिन् सम्यक् नास्ति वा, बहु एतत् उन्नतः अस्ति वा, एतत् नीचम् अस्ति वा, अहं तु भूतले अहं कथम् उपवेशनं करोमि, तत् सर्व गृहीत्वा आसनस्य उचित आसनम् आवश्यकम् अस्ति। तत्र अस्मिन् अध्याये तत्र वर्णनम् अस्ति कि इसलिए कुश
तत्र चैलाजिनकुशोत्तरम् एतत् तस्य वर्णनमस्ति। कुश अस्ति, कुश तत्र वयं सर्वे जानीमः, तत्र कुशासन् अस्ति, तस्य उपरि चैलाजितमित्रं हरिणस्य तत्र चर्मः तत्र धारयति, तत्र तस्य उपरि एक मौ वस्त्रं वा सुलभवस्त्रं तत्र स्थाप्य तत्र सम्यक् आसनं तत्र सिद्धं भवति। तत्र उपविश्य मन एकाग्रं कृत्वा तस्य योगः आरम्भं करणीयं। प्रथमं तु अस्ति जितात्ममनं, कस्मिन् इन्द्रियार्थेषु तस्य अटनं नित्यं भवति, तत् न भवति, तत् तस्य किञ्चित् कठिनमस्ति। इन्द्रियस्य यः कुर्माङ्गानि तस्य वयं कर्तुं चेत् एव मन एकाग्रः भवति। तत्र तदनन्तरम् अस्मिन् अध्याये एव तत्र प्राणायाम, तत्र पद्मासने स्थित्वा तत्र प्राणायाम प्रथमं तु दृष्टि कथं, दृष्टि अस्ति नासाग्रे दृष्टि भवति। वयं योगी पश्यति परन्तु सः शून्यवत् किञ्चिदपि सः न पश्यति, केवल नासाग्रे एकचित्त भवति। केवलं तस्य श्वासोच्छ्वासः कथं चलति ते अपि सः विस्मरणं जाति। तदनन्तरं किञ्चित् अस्मिन् अस्ति अध्याये अस्ति मन एकाग्रं कृत्वा तस्य परमात्मा चिन्तनम् आवश्यकं। तदा ब्रह्मस्थिति, ब्रह्म कः, तत्र सर्वभूतेषु ब्रह्म तत्व एकमेव। यद् ब्रह्म मम हृदये अस्ति तद् एव अन्यत् प्राणिमात्रेषु अपि अस्ति। तदनन्तरम् अस्ति अत्र अन्तिमस्थितिः योगिजनः अन्तिमतः का अस्ति, तत्र एक बोधः अस्ति, तत् त्वम् असि, तत् मीन्स् तद् ब्रह्म अहम् एव, अहं ब्रह्मास्मि। तस्य अन्तिम तस्य अवस्था अस्मिन् अध्याये तत्र सम्यक् वर्णनं कृत्वा तर्हि योगस्थितिः यत्र भगवान् श्रीकृष्णेन तत्र विस्तरेण यत्र कथनं कुर्वन् अस्ति, परन्तु अर्जुनस्य मनसि अन्यत् एकः प्रश्नः अपि अस्ति। योग तु करणीयं, योगस्थितिः प्राप्तिं तु सम्यक् प्रयत्नं कुर्मः चेत् अपि किञ्चित् जनाः यदि योगभ्रष्टः भवति चेत् कथं, तस्य स्थितिः का भवति, ब्रह्मस्थितिः प्राप्तुं न शक्नोति, तत् किं तस्य भविष्यः किं? तत्र भगवान् श्रीकृष्ण वदति, तत्र अर्जुनः वदति कि योगभ्रष्टजनः यस्य एक तत्र उपमा अस्ति, छिन्नं मेघः वत्, तत्र तस्य तत्र नश्यति वा? यः अर्जुनस्य प्रश्नस्य तत्र उत्तरं भगवान् दत्ति। तत्र श्रीमतां गेहे, शुचिनां श्रीमतां गेहे तस्य पुनर्जन्म भवति। तत्र पूर्वजन्मे यः तत्र तपस्या कुर्वन् अस्ति, तत् प्रसादेन एव अग्रिमं जन्म तस्य प्राप्नोति। तत्र किञ्चित् धनिकस्य गृहे वा योगीजनस्य गृहे वा तस्य जन्म भवति। तत्र पूर्वसञ्चितं यः अस्ति तत्र तत् प्राप्य स अग्रे प्रयत्नं तस्य आरम्भं भवति। वयं सर्वे अत्र भारतदेशे तु बहवः जनाः अस्ति, अत्र
अस्माकं ज्ञानेश्वरमाौली अस्ति अष्ट तत्र तस्य आयुः कति अस्ति वा? हा? 21 वर्षमेव। 18 वर्षे सः ज्ञानेश्वरी ग्रन्थं रचयति। ज्ञानेश्वरी ग्रन्थ तु गीतासारः बहु विस्तृततया अस्ति तत्र। तत् तस्मिन् अपि तत्रापि षष्ठाध्यायस्य वर्णनं बहु विस्तृततया अस्ति। चतुश्शताधिकम् ओवि ओवि इत्युक्ते किञ्चित् श्लोकसम अस्ति वा? तत्र चतुश्शताधिक ओवि अस्ति। तस्य यदा भगवद्गीतायां तस्य सूक्तिः अस्ति किल, उद्धरेद आत्मानात्मानं, तथा एव ज्ञानेश्वरी मध्ये अपि माझी मराठाची ये बोलू कौतुके अमृता ते ही पैजा जिंके, तो सः सूक्तिः 6 अध्याये एव। तत्र एक मम अस्ति चिन्तनम् अस्ति, अस्मिन् अध्याये भगवान् योगस्थितिः कः, योगी जनस्य मानसिकस्थितिः कः, तस्य आचरणं किं करणीयम् एतदुक्त्वा स्थगयति। परन्तु ज्ञानेश्वर मौल्य तत्र अग्रिमम् अन्तिमं स्थितिः अपि तत्र वर्णनम् अस्ति। तत्र कुण्डलिनी जागृत अवस्था कः, तस्य बहु विस्तृतं वर्णनम् अस्ति। तत्र कुण्डलिनी कः, तस्य वर्णनम् अस्ति। सर्पिणी च पिल्ली कुङ्कुमे नहाली, एतदृशः सः एकं मूलाधारचक्रे तत्र निद्रितावस्था मध्ये अस्ति। योगी जनः किञ्चित् प्राणापान रुद्ध्वा अदानवायु रुद्ध्वा तस्य किञ्चित् कुण्डलिनी जागृता यदा भवति तत् अस्माकं प्राणः उपरि उपरि गत्वा अस्माकं शरीरे सहस्राधार मस्तिष्के एक सहस्राधार चक्रः अस्ति। तत्र प्राण स्थापयित्वा तत् जनाः, योगी जनाः केवल शरीररूपेण पृथ्वीतले भवति, परन्तु तस्य आत्मा तो संचरति, विश्वे संचरति। अस्माकं ऋषिः अस्ति तस्य ते तदेव अस्माकं दर्शने दार्शनिक अस्ति दर्शनं तत् कणादृषि वा कोऽपि भास्कर वा आर्यभट्ट वा ते सर्व स्वस्य तपसाधनेन एव ते संचरति। तस्य विषयस्य अवलोकनं कृत्वा पुनः शरीरे प्रविशति। तदनन्तरं तस्य अनुभूतिः कः, तस्य लेखनं कुर्वन् अस्ति। तदेव शास्त्रनिर्माणं भवति। अस्माकं शास्त्रनिर्माणं दर्शनशास्त्र अस्ति वा इति मम शङ्का अस्ति। तदेव अस्ति इति किल अहं मन्ये। तर्हि यः योगस्थितिः अन्तिम चरम अवस्था अस्ति योगीजनस्य। तर्हि एक शङ्का मम मस्तिष्के अस्ति, योगः कथं करणीयं, किमर्थं करणीयम् इति अस्माकं दिनचर्याया तस्य आवश्यकम् अस्ति वा? आम्, बहु आवश्यकम् अस्ति। किञ्चित् स्वास्थ्यरक्षणार्थं, मानसिक स्वास्थ्यरक्षणार्थं तस्य योगस्थितिः बहु महत्त्वपूर्णः अस्ति। योगस्थितिः चित्तवृत्तिनिरतं पूर्वे वदन् अस्मि। तस्य किञ्चित् मन एकाग्र करणीयं। तस्य तदेव अस्माकं कोऽपि कार्य अस्ति वा, तत्र अन्तिमं लाभं तु परिणामकारक तस्य फलं प्राप्नुम् इच्छति चेत् तत्र सर्वशक्तियुक्त कार्यं करणीयम् एव। तदेव योगस्य अस्माकं जीवने स्थानम् अस्ति। योग न केवलं तपसि जनानां साधनम् अस्ति। योग तु प्रापञ्चिकजनाय अपि आवश्यकम्
अस्ति इति मम चिन्तनम् अहं यत्र स्थगयामि। नमो नमः। उत्तमं, सम्यक्। किञ्चित् कुत्र कुत्रचित् किञ्चित् विषयान्तरम् अभवत्, किन्तु सम्यक् उक्तवान् सर्वं। किमस्ति, किञ्चित् अहं योजयामि पुनः। आमां निश्चितम्। तत्र मुख्यतः यथा भगवान् उक्तवान्, ज्ञानेश्वर महोदयेन षष्ठाध्याये अधिकं हठयोगविषये उक्तमस्ति। हठयोगः कथं, किमर्थं तर्हि ज्ञानेश्वर महोदय तु हठयोगी आसीत्, तत् परम्परा आसीत् ततः। तर्हि नाथपरम्परा, तत्र सर्वे हठयोगिनः, अतः हठयोगविषये अधिकम् उक्तमस्ति तत्र। किन्तु केवलं हठयोगः इत्युक्ते योगः इति न। तर्हि पतञ्जलियोगशास्त्रे यद् यद् उक्तमस्ति तदपि योग्यम् एव अस्ति। तत्र हठयोगविषये यद् यत् सर्वम् उक्तमस्ति, मया तु एकम् अपि हठयोगिं न दृष्टः हठयोगिं। वयं केवलं यथा भवान् वर्णनं कृतवान्, ते सर्व गच्छन्ति अनन्तरं लिखन्ति वगैरे सर्वम् अस्माकं पुरतः यदस्ति तादृशं कोऽपि इदानीम् अस्माकं पुरतः नास्ति, केवलं ते वदन्ति। अन्यथा तादृशं सामर्थ्यं वा इति सर्वं अशक्यमेव नास्ति। तत् सामर्थ्यमेव केवलं किम् अस्ति कि भगवता यत् स्वरूपमस्ति तेन सह युक्ता भवेत् इति केवलम्। अन्यथा किं भवति, किं वयं श्रद्धा तथा अंधश्रद्धा भवति अनन्तरं। तर्हि श्रद्धा आवश्यकी, किन्तु अंधश्रद्धा इत्युक्ते किं, रूढिविषये यथा उक्तवान्, यथा रूढि भवति एतत् सर्वं मार्जारस्य कथायां यथा उक्तवान् तथैव रूढि भवति। अंधश्रद्धा भवति इत्युक्ते वयं किमपि तत्र योजयामः, एतेन एतत् कृतं, केन दृष्टं न। यथा उदाहरणं वदामि, यदि इदानीं नरेन्द्रमोदी महोदय किं कार्यं करोति अस्माकं पुरतः अस्ति, तस्य सामर्थ्यं वयं पश्यन्तः स्मः। अग्रे गत्वा किम् एकैकं योजयित्वा वयम् अग्रे गत्वा यदि बहूनि वर्षाणि गमिष्यन्ति, केचन जना वदन्ति ते एतदपि शक्यमस्ति, ते किं वदिष्यन्ति, अरे नरेन्द्र मोदी महोदयस्य कृते तु सिद्धिः आसीत्, सः तु उपरि गत्वा उपरि केवलं तत्र पाकिस्तान् देशस्य नष्टं करोति स्म इति अग्रे गत्वा तत् योजयामः। तत्र सत्यमस्ति वा असत्यम् इति वयं ज्ञातुं न शक्नुमः। अतः तस्य उपरि तत्त्वं किमस्ति तत् महत्त्वपूर्णमस्ति। सिद्धि इति सर्वं वदामः, केवलं मया तु न दृष्टं, कोऽपि एकमपि अहं न दृष्टवान्, केवलं पुराणकथायाम् एवं पश्यामः, शृणुमः। अस्तु, भिन्नः विषयः। अत्र तत् केचन विषयान्तरमेव अस्ति। षष्ठोऽध्यायस्य मूलम् उद्दिष्टं किमस्ति पुनः तत्र आगच्छामः। तर्हि पञ्चमाध्यायमध्ये पर्यन्तं यद् उक्तमस्ति तस्य दृढीकरणं प्रथमं तु करोति। ज्ञातात् अज्ञातं प्रति गन्तव्यं किल। तर्हि पञ्चमे अध्याये ज्ञातं किमस्ति, एतत् सर्वं ज्ञातमस्ति। किं कर्म करणीयं, कर्म सन्न्यासः न करणीयः, स्वयमेव तत् करणीयं। पुनः यः कर्मयोगी सः सन्न्यासी अपि, एतत् सर्वं प्रथमम् उक्तमस्ति, तस्य प्रथमं दृढीकरणं करोति। पुनः अतः प्रथमश्लोकद्वये तु एतत् सर्वं स्पष्टीकरोति कि तत्र केवलम् अग्निहोत्रं त्यक्त्वा वनं गत्वा सः सन्न्यासी न इति स्पष्टतया उक्तमस्ति। भगवान् 100% वदति, 100% स्पष्टतया वदति। किमस्ति, अनाश्रितः कर्मफलं, कर्मफलस्य आशा न करोति, कार्यं कर्म करोति, सः एव सन्न्यासी इति स्पष्टतया उक्तमस्ति। अत्र सः एव योगी, सः एव सन्न्यासी, तत्र भेदः एव नास्ति। यः कर्मयोगी सः एव सन्न्यासी, सः एव योगी। यः निराग्नि इत्युक्ते गृह तत्र अग्निहोत्रम् इति एतत् सर्वं पूर्वादत्तम् आसीत् कार्यं। वयम् इदानीं 2025 मध्ये स्वीकुर्मः, किमपि तु गृहत्यागं कृत्वा
संसारे यानि कर्माणि कर्तव्यानि सन्ति तान् त्यक्त्वा यत् कर्म दत्तमस्ति तत् त्यक्त्वा वनं यः गच्छति अग्निहोत्रम् इत्युक्ते इदानीं यः वैद्यः अस्ति तस्य कृते अग्निहोत्रम् इत्युक्ते रुग्णसेवा शिक्षकः अस्ति तत्र पाठनमिति अग्निहोत्रम् अग्निहोत्रस्य रूपं भिन्नं केवलम् इति वयं चिन्तयामः तर्हि अग्निहोत्रं त्यक्त्वा यः सर्वं स्वस्य कृते यत् नियतं कर्म दत्तमस्ति तत् त्यक्त्वा यः वनं गत्वा सर्वं सन्यासं स्वीकरोति सः एव सन्यासी न इति स्पष्टतया उक्तमस्ति केवलं यः कर्मफलं त्यक्त्वा यत् कार्यं कर्म यत् करोति तस्य कृते यत् नियतं कार्य कर्म अस्ति तत् करोति सः एव सन्यासी सः एव योगी तत्र भेदः एव नास्ति सः एव कर्मयोगी सः एव सन्यासी इति प्रथमतः दृढीकरोति एतत् यद्यद् एतावत् उक्तमस्ति पुनः तस्य पुनः दृढीकरणार्थं द्वितीयः श्लोकः अस्ति जनाः यत्र सन्यासमिति वदन्ति तद् कर्मयोग इति स्वीकरोतु इति स्पष्टतया उक्तमस्ति यं सन्यासमिति प्राहुः जनाः यस्य कृते सन्यासं वदति तत् भवान् योगमिति स्वीकरोतु योगमित्युक्ते कर्मयोगमिति स्वीकरोतु किमर्थं यः योगी कर्मयोगी किं करोति संकल्पस्य त्यागं करोति फलाशाया त्यागं करोति यः फलाशाया त्यागं करोति सः एव सन्यासः तेन विना तो भवितुमपि न शक्नोति कर्मयोगी तर्हि कर्मयोगिनः कृते अपि सन्यासः आवश्यकः कस्य सन्यासः कर्मफलाशायाः सन्यासः आवश्यकः अतः सः अपि सन्यासी एव इति प्रथमे श्लोकद्वये क्लियर् कट् वदति भवान् स्पष्टतया वदति तत्र किमपि किं संदिग्धता नास्ति कर्मयोगः आचरणीयः कर्म करणीयमेव यः कर्मयोगी अस्ति सः एव सन्यासी अस्ति अन्यः केवलं यः संसारं त्यजति स यत् नियतं कर्म त्यक्त्वा गच्छति सः सन्यासी न इति स्पष्टतया उक्तमस्ति अनन्तरं पुनः एतत् सर्वं कर्म किमर्थम् आवश्यकमस्ति यः योगं कर्तुम् इच्छति तस्य कृते अपि कर्म इति केवलं कारणं भवति तस्य साधनं भवति तर्हि अनन्तरं तेन साधनेन सः कर्म करोति अतः योग इति विषये अग्रे गच्छति आणि यदा योगारूढः भवति योगी भवति इत्युक्ते यस्य इदानीं ज्ञानप्राप्तिः भवति तदा शान्ति इति भवति तेन सः कर्म करोति तर्हि कार्यकरणभावः भिन्नः भवति अतः एतत् सर्वम् उक्त्वा अनन्तरम् एतत् कर्तुं स्वस्य कृते स्वातन्त्र्यम् अस्ति वा न वा पारतन्त्र्य यदि केवलं प्रकृते अधीनं भगवान् दत्तं भगवता दत्तम् एतत् सर्वं तर्हि मम कृते किमपि मम सामर्थ्यम् आत्मस्वातन्त्र्यम् अस्ति वा न इति तदर्थम् एषः महत्त्वपूर्णः श्लोकः अस्ति एकम् क्षम्यताम् अतः एषः विषयः उद्धरेदात्मनात्मानम् इत्युक्ते स्व आत्मस्वातन्त्र्यम् अस्ति स्वस्य उद्धारः स्वेन एव करणीयः अस्ति इति महत्त्वपूर्णः विषयः तत्र आगतः अतः अनन्तरम् एतत् सर्वं सम्यक् भवान् उक्तवान् सर्वं तर्हि एतत् यः योगी अस्ति कर्मयोगी तस्य किञ्चित् वर्णनं कृतमस्ति सर्वत्र सम्मबुद्धिः तस्य कथं भवति इति एतत् सर्वम् उक्त्वा अनन्तरं एतत् सर्वं समबुद्धिः कथं करणीया एतावत् सर्वं म्हणजे मांजराच्या गळ्यात घंटा बांधायची पण कोणी कशी बांधायची हे सांगितलं पाहिजे ना तर नुसतं हे करा उपाय आहे उपाय सांगितला वाघिणीचं दूध पाजा असं सांगून थांबत नाही मला फोन घेऊन दे ना वर्ग चालू आहे माझा कोणी
ईशा भगिनी अस्तु तर्हि हे अतः तस्य वर्णनं कृतमस्ति कीदृशः सः भवति किन्तु तत् कथं करणीयं बुद्धिसमः कथं करणीयः इति विषये कोऽपि तु उपायः सूचनीयः अतः एतत् सर्वं पतञ्जलियोगं यदुक्तमस्ति अष्टाङ्गयोगः तस्य वर्णनम् अत्र कृतमस्ति अतः तस्य विवरणं भवान् सम्यक् कृतवान् कथं करणीयं स्थानं कथं भवेत् एकाग्रं कथं करणीयम् एतत् सर्वं सम्यक् अनन्तरं कीदृशं यः करोति तस्य अवस्था का अस्ति तस्य वर्णनम् अग्रे तत् मया तस्य वर्णनम् विस्मरणं अग्रे भवति। अस्ति कीदृशी तस्य परिस्थितिः अस्ति तस्य मनः कथम् अस्ति कथम् आनन्दम् अनुभवति सर्वं पुनः तस्य समबुद्धि यदा समबुद्धि कथं करणीया किमर्थं करणीया आदौ उक्तवान् अनन्तरं कथं करणीयम् इति उक्तवान् अनन्तरं यस्य समबुद्धिः भवति तस्य वर्तनं कथं भवति तस्य वर्णनं करोति पुनः तत्र समबुद्धिः सर्वत्र समपश्यति तर्हि तत्र तेन किं भवति तस्य बुद्धिः शनैः शनैः कथम् एतत् सर्वं भवति तस्य मनः यत् चञ्चलमस्ति तस्य नियन्त्रणं तेन सम्यक् भवान् सम्यक् तस्य वर्णनं कृतवान् एतत् सर्वं सर्वत्र तस्य दृष्टिः भवति सर्वत्र भगवन्तम् एव पश्यति तादृशं तस्य वर्णनं भवति एतत् सर्वं कृत्वा पुनः प्रश्नः आगच्छति भवान् तु सर्वम् उक्तवान् किन्तु तत्तु किंचित क्लेशाय एव म्हणजे IIT ला ऍडमिशन मिळवण्यासारखंच आहे ते त्याच्यासाठी ऍडमिशन मिळवणं अवघड आहे सगळं कसं करता येईल ते भवान् यत् योगम् उक्तवान् तत्तु क्लेशाय भवति किमर्थं कारण सः वदति एतत् सर्वं मनः तु चञ्चलं तस्य नियन्त्रणं कथम् अशक्यमेव तदा सः वदति अशक्यं नास्ति क्लेशाय निश्चयेन नास्ति किन्तु अशक्यं नास्ति तस्य कृते संशयः मास्तु मनसि आत्मविश्वासः भवेत् अतः संशयात्मा अस्ति तस्य कृते सर्वम् अशक्यमेव यथा वयं वदामः वाक्यद्वयं बहु सुलभम् अस्ति समयः नास्ति शक्यं नास्ति अहमपि वदतु संस्कृतभारत्याः कार्यं किमर्थं न करोति किमपि तु कार्यं करोतु तदा तस्य उत्तरं वाक्यद्वयम् अस्ति समयः नास्ति शक्यं नास्ति समयः कस्यापि कृते नास्ति एव अतः भगवान् वदति संशयात्मा विनश्यति यस्य मनसि संशयः अस्ति तेन किमपि न करणीयं तस्य कृते समयः अपि नास्ति शक्यमपि नास्ति न भवति एव शक्यं करणीयमस्ति संशयस्य नाशः करणीयः अस्ति मया शक्यमस्ति वा न शक्यम् अस्ति मया करणीयमेव एषः भावः तत्र महत्त्वपूर्णः अतः तत्र असंशयात्मा यस्य संशयः अस्ति तस्य कृते तद् अशक्यमेव न शक्यमेव किन्तु यस्य मनसि आत्मविश्वासः अस्ति तस्य कृते एतत् शक्यमस्ति कथं शक्यमस्ति अत्र तु भगवान् अपि स्वयं स्वीकरोति असंशयं यथा भवान् वदति एतत् कार्यं कठिनम् अस्ति एव तस्य न कोऽपि संशयः मनसः नियन्त्रणं क्लेशाय अस्ति एव किन्तु तत् अपि सर्वं प्रयत्नेन अभ्यासेन शक्यम् अस्ति शक्यं करणीयम् अस्ति शक्यं करणीयं पुनः तस्य कृते समयः नास्ति न समयस्य चौर्यं करणीयं समयस्य सम्यक् योजनां यदि कुर्मः तर्हि सर्वं शक्यं भवति समयः कस्यापि कृते कदापि नास्ति किन्तु प्रत्येकं जनस्य कृते समयः अस्ति अपि समयस्य यदि चौर्यं कुर्मः चौर्यं कृत्वा सम्यक् नियोजनं कुर्मः तर्हि समयः मोदी महोदयं पश्यतु यत् कार्यं करोति समयः नास्ति यदा कदापि न वदति कुत्रापि कुत्र गच्छति किं करोति शक्यम् अस्ति तथैव भगवान् वदति एतद् अशक्यं नास्ति तर्हि प्रयत्नं करोतु किन्तु पुनः प्रश्नः अस्ति अहं प्रयत्नं करोमि किन्तु प्रयत्नं कृत्वा अपि एतत् सर्वं तस्य कृते समयः आवश्यकः अस्ति किल अभ्यासः आवश्यकः अभ्यासस्य कृते कालः अपेक्षितः यदि तत्पूर्वमेव मम मृत्युः भवति तर्हि कथम् एतत् सर्वं यद् योगस्य विषये मम यत् अध्ययनमस्ति एतत् सर्वम् अहं कृत्वा मध्ये एव स्थगितः भवति केनापि कारणेन तर्हि योगात् चलितमानसः
तस्य गतिः का भविष्यति इति तर भवान् सम्यक् उक्तवान् तस्य कृते किमस्ति अग्रे गत्वा तस्य उत्तमं जन्म प्राप्य सः अग्रे अपि गन्तुं शक्नोति इति तस्य अग्रे यथा ज्ञानेश्वरस्य उदाहरणं सम्यक् अस्ति तादृशाः ये जनाः पूर्वमेव कृतवन्तः ज्ञानेश्वर महोदयस्य एतदेव जन्म नास्ति जन्म न स्यात् आदौ एतत् सर्वं कृत्वा अन्तिमा स्थितिः एतस्मिन् जन्मनि तेन प्राप्ता अस्तु तादृशमेव अस्ति पुनः अन्ते पुनः हरिदासस्य कथा मूलपदे अन्ते पुनः तस्माद् योगी किं तपः महत्वपूर्णं किन्तु ज्ञानमपि महत्वपूर्णं सर्वं महत्वपूर्णं किन्तु योगी सर्वोत्कृष्टः योगी इत्युक्ते कर्मयोगी नियतं कर्मफलाशां त्यक्त्वा ज्ञानमूलकं भक्तिप्रधानं कर्मयोगः यः आचरति सः सर्वश्रेष्ठः इति पुनः हरिदासस्य कथा अतः कर्मयोगः आचरणीयः पुनः तदर्थं किं पुनः श्रद्धा अपि आवश्यकी इति अत्र उक्तमस्ति तर्हि तत्र केवलं कर्म तु करणीयं ज्ञानम् आवश्यकं किन्तु तदेव करणीयम् इति न यदि निष्कामकर्मयोगस्य कृते यदि श्रद्धायाः अपि तत्र योजना भवति तर्हि तत् सम्यक् भवति अतः कर्मयोगं यदा यदा आचरति तदा श्रद्धावान् भूत्वा मम अपि श्रद्धया एव सर्वं शक्यमस्ति श्रद्धा एव नास्ति तर्हि संशयात्मा अपि नश्यति यस्य मनसि केवलं संशयः अस्ति तस्य कृते किमपि शक्यं नास्ति श्रद्धा आवश्यकी तत् श्रद्धया मम भजनं करोतु मम चिन्तनं करोतु मम चिन्तनं कृत्वा कर्मयोगम् आचरतु इति अन्तिमम् उक्त्वा तत्र स्थगयति तर्हि मम चिन्तनम् इति किं तस्य विषये सप्तमे अध्याये तत्र एकैकं तस्य उपस्थापनम् आदौ अस्ति एव अस्तु अद्य समयः समाप्तः ये अवशिष्टाः अग्रिमे सोमवासरे गुरुवासरे शक्यमस्ति वा पश्यामः अन्यथा गुरुवासरे अग्रे गच्छामः तावत् सप्तमाध्याय अष्टम नवम दशम एकादश तस्य कृते केनापि न स्थापितमस्ति त्रयोदश चतुर्दश षोडश सप्तदश तर्हि अन्येषां कृते अपि अत्र अवसरः अस्ति इदानीं तर्हि दिनद्वये त्रये सिद्धतां कृत्वा अत्र स्थापयन्तु प्रथमं स्थापयन्तु अत्र अहम् एतत् वदिष्यामि इति तेन एव प्रयत्नः भवति दिनत्रये एतत् मया करणीयमिति प्रथमं निश्चयं कृत्वा स्थापयतु अत्र प्रयत्नेन सर्वं शक्यं भवति उत्तमं भवति सर्वैः उत्तमम् उक्तमस्ति सम्यक् अस्तु सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः अस्तु मिलामः नमो नमः पुनर्मिलामः पुनर्मिलामः